अत एकादशोऽध्यायः। लोमश उवाच न वेद अध्ययनं किञ्चित् जानाति न जपं तदा ध्यानं न देवतानां च न च एव आराधनं तथा न आसनं वेद विप्रः असौ प्राणायामं तथा पुनः प्रत्याहारं तु नो वेद भूतशुद्धिश्च कारणं न मन्त्रकीलकं चाप्यं गायत्रीं च न वेदसः शौचं स्नानविधिं चैव तथा च आचमनकं पुनः प्राणाग्निहोत्रं न वेद बलिदानं न च अतिथिं न संध्यां समिदः होमं विवेद च तथा मुनिः सः अकरोत् प्रातरुत्थाय यत्किञ्चित् दन्तधावनं स्नानं च शूद्रवत् तत्र गङ्गायां मन्त्रवर्जितं फलानि आधाय वन्यानि मध्याह्ने अपि यदृच्छया भक्ष्य परिज्ञानं न जानाति षटः तथा सत्यं ब्रूते स्थितस्तत्र न अनृतं वदते पुनः जनैः सत्यतपा नाम कृतम् अस्य द्विजस्य वै न अहितं कस्यचित् कुर्यात् न तथा अविहितं कर्हिचित् सुखं सुपिति तत्रैव निर्भयः चिन्तयन् इति कदा मे मरणं भावि दुःखं जीवामि कानने जीवितं दीक्षा मूर्खस्य तरसां मरणं ध्रुवं देवेन अहं कृतः मूर्खः न अन्यत्र कारणं मम प्राप्य चैव उत्तमं जन्म वृथा जातं मम अधुना यथा बन्द्या सुरूपा च यथा वा निष्फलो द्रुमः आदुग्धदोहादेनुश्च तथा अहं निष्फलः कृतः किन्नु निन्दामि अहं दैवं नूनं कर्म मम ईदृशं न दत्तं पुस्तकं कृत्वा ब्राह्मणाय महात्मने न वै विद्या मया दत्ता पूर्वजन्मनि निर्मला तेन अहं कर्मयोगेन शठो अस्मि च द्विज अधमः न च तीर्थे तपस्तप्तं सेविता न च साधवः न द्विजाः पूजिता द्रव्यैः तेन जातो अस्मि दुष्टदीः वर्तन्ते मुनिपुत्राश्च वेदशास्त्र अर्थपारगाः अहं सुमूढः सञ्जातः दैवयोगेन केनचित् न जानामि तपस्तप्तुं किं करोमि सुसाधनं मिथ्या अयं मे अत्र संकल्पः न मे भाग्यं शुभं किल दैवमेव परं मन्ये दिक्पौरुषम् अनर्थकं मृता श्रमकृतं कार्यं दैवात् भवति सर्वथा ब्रह्मा विष्णुश्च रुद्रश्च शक्राद्याः किल देवताः कालस्य वशगाः सर्वे कालो हि दुरतिक्रमः एवं विदान् वितर्कांस्तु कुर्वाणः अहर्निशं द्विजः स्थितः तत्र आश्रमे तीरे जान्याः पावने स्थले विरक्तः स तु सञ्जातः स्थितः तत्र आश्रमे द्विजः कालातिवाहनं शान्तः चकार विजने वने एवं स्थितस्य तु वने विमल उदके वै वर्षाणि तत्र नवपञ्चगतानि कामं न आराधनं न च जपं न विवेद मन्त्रं कालातिवाहनम् असौ कृतवान् वने वै जानाति तस्य विततं व्रतमे एव लोकः सत्यं वदति अपि मुनिः किल नाम जातं यशश्च सकलेषु जनेषु कामं सत्यव्रतो अयम् अनिशं न मृषा अभिभाषी तत्र एकदा तु मृगयां रममाण एव प्राप्तः निषटः धृतचापबाणः क्रीडन् वने अतिविपुले यमतुल्यदेहः क्रूर आकृतिः हनन कर्मणि च अतिदक्षः तेन अतिकृष्टेन शरणेन विद्धः कोलः किरातेन धनुर्धरेण पलायमानः भयविह्वलश्च मुनेः समीपं विद्रुतः जगाम विकम्पमानः रुधिर आर्द्रदेहः यदा जगाम आश्रममण्डलं वै कोलः तदा अतीव दयार्द्रभावं प्राप्तः मुनिः तत्र समीक्ष्य दीनम् अग्रे व्रजन्तं रुद्र आर्द्रदेहं दृष्ट्वा मुनिः सूकरमाशुविद्धं दया अभिवेशात् अतिकम्पमानः सारस्वतं बीजमथ उच्चकार अज्ञातपूर्वं च तथा अश्रुतं च दैवात्मुखे वै सम्
उपागतं च न ज्ञातवान् बीजमसौ विमूढः ममज्जशोके स मुनिः महात्मा कोलः प्रविश्याश्रममण्डलं तद् गतः निकुञ्जे प्रविलीय गूढम् अप्राप्तमार्गः दृढनिर्विण्णचेताः मानः शरपीडितत्वात् ततक्षणाद् आकरणान्तकृष्टं चापं ददानः अतिकराळदेहः प्राप्तः तदन्ते स च मृग्यमाणः निषादराजः किल काल एव दृष्ट्वा मुनिं तत्र कुश आसने स्थितं नाम्ना तु सत्यव्रतम् अद्वितीयं व्याधः प्रणम्य प्रमुखे स्थित असौ पप्रच्छ कोलः क्व गतः द्विजेश जानामि ते अहं सुव्रतं प्रसिद्धं तेन अद्य पृच्छे मम बाणविद्धः क्षुधार्तितं मे सकलं कुटुम्बं विभर्तुकामः किल आगतो अस्मि वृत्तिः मम एषा विहिता विधात्रा न अन्य अस्ति विप्रेन्द्र ऋतं ब्रवीमि भर्तव्यमेव इह कुटुम्बम् अञ्जसा केनापि उपायेन शुभ अशुभेन सत्यं ब्रवीतु अद्य सत्यव्रतो असि क्षुधातुरः वर्तते पोष्यवर्गः क्व असौ गतः सूकरः बाणविद्धः पृच्छामि अहं बाणव ब्रूहितूर्णं तेन इति पृष्टः स मुनिर्महात्मा वितर्कमग्नः प्रबभूव कामं सत्यव्रतं मे अद्य भवेत् न भग्नं न दृष्टः इति उच्चरितेन किं वै गतो अत्र कोलः शरविद्धदेहः कथं ब्रवीमि अद्य अमृषा वा क्षुधार्तितो अयं परिपृच्छतीव दृष्ट्वा हनिष्यति अपि सूकरं वै सत्यं न सत्यं खलु यत्र हिंसा दयान्वितं च अनृतमेव सत्यं हितं नराणां भवति इह येन तदेव सत्यं न तथा अन्यथा एव हितं कथं स्याद् उभयोः विरुद्धयोः तद उत्तरं किं न यथा मृषा वचः विचारयन् वाडव धर्मसङ्कटे न प्राप वक्तुं वचनं यथा उचितं बाणाहतं वीक्ष्य दयान्वितं च कोलं तदन्ते समुदाहृतं वचः तेन प्रसन्ना निजबीजतः शिवा विद्यां तु रापां प्रददौ स तस्मै बीज उच्चारणतः देव्याः विद्या प्रस्फुरित अखिल वाल्मीकेः च यथा पूर्वं तथा स हि अभवत् कविः तम् उवाच द्विजः व्याधं सम्मुखस्थं धनुर्धरं सत्यकामः तु धर्मात्मा श्लोकमेकं दयापरः या पश्यति न सा ब्रूते या ब्रूते सा न पश्यति अहो व्याध स्वकार्यार्थिन् किं पृच्छसि पुनः पुनः इति उक्तः तु तदा तेन गतो असौ पशुः पुनः निराशः सूकरे तस्मिन् परावृत्तः निज आलये ब्राह्मणस्तु कविः जातः प्राचेतस इव अपरः प्रसिद्धः सर्वलोकेषु नाम्ना सत्यव्रतो द्विजः सारस्वतं ततो बीजं जजाप विधिपूर्वकं पण्डितश्च अतिविख्यातः द्विजः असौ धरणीतले प्रतिपर्वसु गायन्ति ब्राह्मणाः यद्यशः सदा आख्यानं च अतिविस्तीर्णं स्तुवन्ति मुनयः किल तच्छ्रुत्वा सदनं तस्य समागत्य तदाश्रमे येन त्यक्तः पुरा तेन गृहं नीतः अतिमानितः तस्मात् राजन् सदा सेव्या पूजनीया च भक्तितः आदिशक्तिः परादेवी जगतां कारणं हि सा तस्याः यज्ञं महाराज कुरु वेदविधानतः सर्वकामप्रदं नित्यं निश्चयं कथितं पुरा स्मृता सम्पूजिता भक्त्या ध्याता च उच्चारिता स्तुता ददाति वाञ्छितान् अर्थान् कामदा तेन कीर्त्यते अनुमानम् इदं राजन् कर्तव्यं सर्वथा बुधैः दृष्ट्वा रोगयुतान् दीनान् क्षुदितान् निर्धनान् शठान् जनान् आर्तांस्तथा मूर्खान् पीडितान् वैरिभिः सदा दासान् आज्ञाकरान् क्षुद्रान् विकलान् विह्वलान् अथ अतृप्तान् भोगे सदा आर्थान् अजितेन्द्रियान् तृष्णा अधिकान् अशक्तांश्च सदा अधिपरिपीडितान् तथा विभवसम्पन्नान् पुत्रपौत्रविवर्धनान् पुष्टदेहांश्च संभोगैः संयुतान् वेदवादिनः राजलक्ष्म्या युतान् शूरान् वशीकृत जनानथ स्वजनैः
अभियुक्तांश्च सर्वलक्षणलक्षितान् स्मृता सम्पूजिता भक्त्या ध्याता च उच्चारिता स्तुता ददाति वाञ्छितान् अर्थान् कामदा तेन कीर्तये अनुमानम् इदं राजन् कर्तव्यं सर्वथा बुधैः दृष्ट्वा रोगयुतान् दीनान् क्षुतिदान् निर्धनान् षठान् जनान् आर्तां सदा मूर्खान् पीडितान् वैरिभिः सदा दासान् आज्ञाकरान् शूद्रान् विकलान् विह्वलान् अथ अतृप्तान् भोजने भोगे सदा आर्तान् अजितेन्द्रियान् तृष्णा अधिकान् अशक्तांश्च सदा अधिपरिपीडितान् तथा विभवसम्पन्नान् पुत्रपौत्र विवर्धनान् पुष्टदेहांश्च सम्भोगैः संयुतान् वेदवादिनः राजलक्ष्म्या युतान् शूरान् वशीकृतजनानथ स्वजनैः अवियुक्तांश्च सर्वलक्षणलक्षितान् व्यतिरेक अन्वयाभ्यां च विचेतव्यं विचक्षणैः येभिः न पूजिता देवी सर्वार्थफलदा शिवा समाराधिता च तथा नृभिः येभिः सदा अम्बिका यतः अमी सुखिनः सर्वे संसारे अस्मिन् न संशयः व्यास उवाच इति राजन् श्रुतं तत्र मया मुनिसमागमे नौमशस्य मुखात् कामं देवी माहात्म्यमुत्तमम् इति सञ्चिन्त्य राजेन्द्र कर्तव्यं च सदा अर्चनं भक्त्या परमया देव्याः प्रीत्या च पुरुषऋषभ इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे सत्यव्रताख्यानवर्णनं नाम एकादशोऽध्यायः। श्रीहरये नमः। अथ द्वादशोऽध्यायः। राजोवाच वद यज्ञविदं सम्यक् देव्याः तस्याः समन्ततः श्रुत्वा करोमि अहं स्वामिन् यथा शक्तिः अतन्द्रितः पूजाविधिं च मन्त्रांश्च होमद्रव्यम् असंशयं ब्राह्मणाः कतिसङ्ख्याश्च दक्षिणाश्च तथा पुनः। व्यास उवाच शृणु राजन् प्रवक्ष्यामि देव्याः यज्ञं विधानतः त्रिविधं तु सदा ज्ञेयं विधिदृष्टेन कर्मणा सात्विकं राजसं चैव तामसं च तथा परं मुनीनां सात्विकं प्रोक्तं नृपाणां राजसं स्मृतं तामसं राक्षसानां वै ज्ञानिनां तु गुण उज्जितं विमुक्तानां ज्ञानमयं विस्तरात् ब्रवीमि ते दोषः कालः तथा द्रव्यं मन्त्राश्च ब्राह्मणाः तथा श्रद्धा च सात्विकी यत्र तं यज्ञं सात्विकं विदुः द्रव्यशुद्धिः क्रियाशुद्धिः मन्त्रशुद्धिश्च भूमिप भवेत् यदि तदा पूर्णं फलं भवति न अन्यथा अन्याय उपार्जितेन एव द्रव्येण सुकृतं कृतं न कीर्तिः इह लोके च परलोके न तत्फलं तस्मात् न्याय अर्जितेन एव कर्तव्यं सुकृतं सदा यशसे परलोकाय भवति एव सुखाय च प्रत्यक्षं तव राजेन्द्र पाण्डवैस्तु मकः कृतः राजसूयः क्रतुवरः समाप्त वरदक्षिणः यत्र साक्षात् हरिः कृष्णः यादवेन्द्रः महामनाः ब्राह्मणाः पूर्णविद्याश्च भारद्वाज आदयः तथा कृत्वा यज्ञं सुसम्पूर्णं मासमात्रेण पाण्डवैः प्राप्तं महत्तरं कष्टं वनवासश्च दारुणः पीडनं चैव पाञ्चाल्याः तथा द्यूते पराजयः वनवासः महत्कष्टं क्व गतं मखजं फलं दासत्वं च विराटस्य कृतं सर्वैः महात्मभिः कीचकेन परिक्लिष्टा द्रौपदी च प्रमद्वरा आशीर्वादा द्विजातीनां क्व गता शुद्धचेतसां भक्तिर्वा वासुदेवस्य क्व गता तत्र सङ्कटे न रक्षिता तथा बाला केनापि द्रुपदात्मजा प्राप्तकेशग्रहकाले साध्वी च वरवर्णिनी किम् अत्र चिन्तनीयं वै धर्मवैगुण्यकारणं केशवे सति देवेशे धर्मपुत्रे युधिष्ठिरे भवितव्यम् इति प्रोक्ते निष्फलः स्यात् तद् आगमः वेदमन्त्राः तथा अन्ये च वितताः स्युः असंशयं साधनं निष्फलं सर्वम् उपायश्च निरर्थकः भवितव्यं भवति एव वचने प्रतिपादिके आगमः अपि अर्थवादः स्यात् क्रियाः सर्वा निरर्थकाः स्वर्गार्थान् च तपः व्यर्थं वर्णधर्मश्च वैतथा सर्वं प्रमाणं व्यर्थं स्यात् भवितव्ये कृते हृदि उभयं चापि मन्तव्यं दैवं च उपाय एव च कृते कर्मणि चेत् सिद्धिः विपरीता यदा भवेत् वैगुण्यं कल्पनीयं स्यात् प्राज्ञैः पण्डितमौलिभिः तत्कर्म बहुधा प्रोक्तं विद्वद्भिः कर्मकारिभिः कर्तृभेदात् मन्त्रभेदात् द्रव्यभेदात् तथा पुनः यथा मघवता पूर्वं विश्वरूपः वृतो गुरुः विपरीतं कृतं तेन कर्म मातृहिताय वै
देवेभ्यः दानवेभ्यस्तु स्वस्ति इति उक्त्वा पुनः पुनः असुराः मातृपक्षीयाः कृतं तेषां च रक्षणं दैत्यान् दृष्ट्वा अतिसम्पुष्टान् चुकोप मघवा तदा शिरांसि तस्य वज्रेण चिच्छेद तरसा हरिः क्रियावैगुण्यम् अत्र एव कर्तृभेदात् असंशयं नोचेत् पाञ्चालराजेन रोषेण अपि कृता क्रिया भारद्वाजविनाशाय पुत्रस्य उत्पादनाय च दिष्टद्युम्नः समुत्पन्नः वेदिमद्याच्च द्रौपदी पुरा दाशरथेन अपि पुत्रेष्टिस्तु कृता यदा अपुत्रस्य सुताः तस्य चत्वारः प्रजज्ञिरे अतः क्रिया कृता युक्त्या सिद्धिदा सर्वथा भवेत् अयुक्त्या विपरीता स्यात् सर्वथा नृपसप्तमः पाण्डवानां यथा यज्ञे किञ्चित् वैगुण्य योगतः विपरीतं फलं प्राप्तं निर्जितास्ते दुरोदरे सत्यवादी तथा राजन् धर्मपुत्रः युधिष्ठिरः द्रौपदी च तथा साध्वी तथा अन्ये अपि अनुजाः शुभाः कुद्रव्ययोगात् वैगुण्यं समुत्पन्नं मखे अथवा स अभिमानैः कृतात् वापि दूषणं समुपस्थितं राजसाः द्रव्यबहुलाः सयूपाश्च सुसंस्कृताः क्षत्रियाणां विषां चैव स अभिमानाश्च वैमकाः तामसादानवानां वै सक्रोधाः मद्वर्धकाः स अमर्षाः संस्कृताः क्रूराः मकाः प्रोक्ता महात्मभिः मुनीनां मोक्षकामानां विरक्तानां महात्मनां मानसस्तु स्मृतः यागः सर्वसाधनसंयुतः अन्येषु सर्वयज्ञेषु किञ्चित् न्यूनं भवेदपि द्रव्येण श्रद्धया वापि क्रियया ब्राह्मणैः तथा देशकालपृथग्द्रव्यसाधनैः सकलैः तथा न अन्यः भवति पूर्णः वै तथा भवति मानसः प्रथमं तु मनः शोध्यं कर्तव्यं गुणवर्जितं शुद्धे मनसि देहौ वै शुद्ध एव न संशयः इन्द्रिय अर्थपरित्यक्तं यदा जातं मनः शुचि तदा तस्य मखस्य असौ प्रभवेत् अधिकारवान् तदा असौ मण्डपं कृत्वा बहुयोजनविस्तृतं स्तम्भैश्च विपुलैः श्लक्ष्णैः यज्ञीयद्रुमसम्भवैः वेदीं च विशदां तत्र मनसा परिकल्पयेत् अग्नेयः अपि तथा स्थाप्य विधिवत् मनसा किल ब्राह्मणां च वरणं तथा एव प्रतिपाद्य च ब्रह्मा अध्वर्यु तथा होता प्रस्तोता विधिपूर्वकम् उद्गाता प्रतिहर्ता च सभ्याश्च अन्ये यथाविधि पूजनीया प्रयत्नेन मनसा एव द्विजोत्तमाः प्राणो अपान तथा व्यानः समान उदान एव च पावकाः पञ्च एव एते स्थाप्या वै वेद्यां विधानतः गार्हपत्य तथा प्राणः पत्यः तथा प्राणः अपानश्च आहवनीयकः दक्षिणाग्निः तथा व्यानः समानश्च आवसत्यकः सभ्य उदानः स्मृता हि एते पावकाः परम उत्कटाः द्रव्यं च मनसा भाव्यं निर्गुणं परमं शुचि मन एव तदा होता यजमानः तथैव तत् यज्ञादिदेवता ब्रह्म निर्गुणं च सनातनं फलदा निर्गुणा शक्तिः सदा निर्भेददा शिवा ब्रह्मविद्या अखिल आधारा व्याप्य सर्वत्र संस्थिता तद् उद्देशेन तद्द्रव्यं हुवेत् प्राणाग्निषु द्विजः पश्चाच्चित्तं निरालम्बं कृत्वा प्राणान् अपि प्रभो कुण्डली मुखमार्गेण हुनेत ब्रह्मणि शाश्वते स्वानुभूत्या स्वयं साक्षात् स्व आत्मभूता महेश्वरी समाधिना एव योगेन ध्यायेत् चेतसि अनाकुलः सर्वभूतस्थमात्मानं सर्वभूतानि च आत्मनि यदा पश्यति भूतात्मा तदा पश्यति तां शिवां दृष्ट्वा तां
ब्रह्मवित् भूयात् सच्चिदानन्दरूपिणीं तदा मायादिकं सर्वं दग्धं भवति भूमिप प्रारब्धं कर्म मात्रं तु यावत् देहं च तिष्ठति जीवन्मुक्तः तदा जातः मृतः मोक्षमवाप्नुयात् कृतकृत्यः भवेत्तात यो व्यजेत जगदम्बिकां तस्मात् सर्वप्रयत्नेन ध्येया श्रीभुवनेश्वरी श्रोतव्या चैव मन्तव्या गुरुवाक्य अनुसारतः राजन् एवं कृतः यज्ञः मोक्षदः न अत्र संशयः अन्ये यज्ञाः स कामाः तु प्रभवन्ति क्षय उन्मुखाः अग्निष्ठोमेन विधिवत्स स्वर्गकामः यजेत् इति वेदानुशासनं च एतत् प्रवदन्ति मनीषिणः क्षीणे पुण्ये मृत्युलोकं विशन्ति च यथामति तस्मात् मानसः श्रेष्ठः यज्ञः अपि अक्षय एव सः न राज्ञा साधितुं योग्यः मको असौ जयमिच्छत तामसस्तु कृतः पूर्वं सर्पयज्ञः त्वया अधुना वैरं निर्वाहितं राजन् तक्षकस्य दुरात्मनः यत्कृते निगताः सर्पाः त्वया अग्नौ कोटिशः परे देवी यज्ञं कुरुष्व अद्य विततं विधिपूर्वकं विष्णुना कृतः पूर्वं सृष्टि आदौ नृपसप्तम तथा त्वं कुरु राजेन्द्र विधिं ते प्रब्रवीमि अहं ब्राह्मणाः सन्ति राजेन्द्र विधिज्ञाः वेदवित्तमाः देवी बीजविधानज्ञाः मन्त्रमार्गविचक्षणाः याजकाः ते भविष्यन्ति यजमानः त्वमेव हि कृत्वा यज्ञं विधानेन दत्त्वा पुण्यं मकार्जितं समुद्धर महाराज पितरं दुर्गतिं गतं विप्र अवमानजं पापं दुर्घटं नरकप्रदं तथैव शापचः दोषः प्राप्तः पित्रा तव अनग तथा दुर्मरणं प्राप्तं सर्पदंशेन भूभुजा अन्तराले तथा मृत्युः न भूमौ कुशसंस्तरे न संग्रामे न गंगायां स्नानदान आदिवर्जितं मरणं ते पितुः तत्र सौदे जातं कुरुद्वः कृपणानि च सर्वाणि नरकस्य नृपोत्तम तत्र एकं कारणं तस्य न जातं च अतिदुर्लभम् यत्र यत्र स्थितः प्राणी ज्ञात्वा कालं समागतं साधनानाम् अभावे अपि हि अवशः च अतिसङ्कटे यदा निर्वेदमायाति मनसा निर्मलेन वै पञ्चभूतात्मकः देहः मम किञ्च अत्र दुःखदं पततु अद्य यथा कामं मुक्तो अहं निर्गुणः अव्ययः नाशात्मकानि तत्त्वानि तत्र का परिदेवना ब्रह्मैव अहं न संसारी सदा मुक्तः सनातनः देहेन मम सम्बन्धः कर्मणा प्रतिपादितः तानि सर्वाणि मुक्तानि शुभानि च इतराणि च मनुष्यदेहयोगेन सुखदुःखानुसाधनात् विमुक्तः अतिभयात् घोरात् अस्मात् संसारसङ्कटात् इति एवं चिन्त्यमानस्तु स्नानदानविवर्जितः मरणं चेदवाप्नोति स मुच्येत् जन्म दुःखतः एषा काष्ठा परा प्रोक्ता योगिनामपि दुर्लभा पिता ते नृपशार्दूल श्रुत्वा शापं द्विजा उदितं देहे ममत्वं कृतवान् न निर्वेदम् अवाप्तवान् नीरोगः मम देहोऽयं राज्यं निकटकण्टकं कथं जीवामि अहं कामं मन्त्रज्ञानम् आनयन्तु वै औषधं मणिमन्त्रं च यन्त्रं परमकं तदा आरोहणं तदा सौदे कृतवान् नृपतिः तदा न स्नानं न कृतं दानं न देव्याः स्मरणं कृतं न भूमौ शयनं चैव दैवं मत्वा परं तथा मग्नः मोहार्णवे घोरे मृतः सौदे अहिना हतः कृत्वा पापं कलेहे योगात् तापसस्य अवमानजम् अवश्यमेव नरकम् एतैः आचरणैः भवेत् तस्मात् तं पितरं पाप समुद्धर नृपोत्तम सूत उवाच इति श्रुत्वा वचस्तस्य व्यासस्य अमिततेजसः स अश्रुकण्टकः अतिदुःखार्थः बभूव जनमेजयः दिक् इदं जीवितं मे अद्य पिता मे नरके स्थितः तत्करोमि यथैव अद्य स्वर्गं याति उत्तरासुतः इति श्रीमद्भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे अम्बा यज्ञविधानवर्णनं नाम द्वादशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ त्रयोदशोऽध्यायः राजोवाच हरिणातु कथं यज्ञः कृतः पूर्वं पितामहः जगत्कारणरूपेण विष्णुना प्रभविष्णुना के सहायाः तु तत्र आसन् ब्राह्मणाः के महामते ऋत्विजः वेदतत्त्वज्ञाः तन्मे ब्रूहि परन्तप पश्चात् करोमि अहं यज्ञं विधिदृष्टेन कर्मणा श्रुत्वा विष्णुकृतं यागम् अम्बिकायाः समाहितः व्यासोवाच राजन् शृणु महाभाग विस्तरं परम अद्भुतं यदा भागवता यज्ञः कृतश्च विधिपूर्वकः विसर्जिता यदा देव्या दत्त्वा शक्तिंश्च ताः त्रयः
काजेशाः खा अज ईशाः पुरुषाः जाताः विमानवरम् आस्थिताः प्राप्ताः महार्णवं घोरं त्रयः ते विबुधोत्तमाः चक्रुः स्नानानि वासार्थं समुत्पाद्य धरां स्थिताः आधारशक्तिः अचला मुक्ता देव्या स्वयं ततः तद् आधारा स्थिता जाता धरा मेधः समन्विता मधुकैटभयोः मेधः संयोगात् मेदिनी स्मृता धारणाच्च धरा प्रोक्ता पृथ्वी विस्तारयोगतः मही चापि महीयः तु आदृता सा शेषमस्तके गिरयश्च कृता सर्वे धरणार्थं प्रविस्तराः लोहकीलं यथा काष्ठे तदा ते गिरयः कृताः महीधराः महाराज प्रोच्यन्ते विबुधैः जनैः जातरूपमयो मेरुः ब्रह्मयोजनविस्तरः कृता मणिमयैः शृङ्गैः शोभितः परमाद्भुतः मरीचिः नारदो अत्रिश्च पुलस्त्यः पुलः क्रतुः दक्षो वसिष्ठ इत्येते ब्रह्मणः प्रतिताः सुताः मरीचेः कश्यपः जातः दक्षकन्याः त्रयोदश ताभ्यः देवाश्च दैत्याश्च समुत्पन्ना हि अनेकशः ततस्तु काश्यपे सृष्टिः प्रवृत्ता च अधिविस्तरा मनुष्य पशु सर्पादि जातिभेदैः अनेकदा ब्रह्मणश्च अर्धदेहा तु मनुः स्वायम्भुवः अभवत् शतरूपा तथा नारी सञ्जाता वामभागतः प्रियव्रत उत्थानपादौ सुतौ तस्याः बभूवतुः तिस्रः कन्याः वरारोहाः हि अभवन् अतिसुन्दराः एवं सृष्टिं समुत्पाद्य भगवान् कमलोद्भवः चकार ब्रह्मलोकं च मेरुशृङ्गे मनोहरं वैकुण्ठं भगवान् विष्णु रमारमणम् उत्तमं क्रीडास्थानं सुरम्यं च सर्वलोक उपरिस्थितं शिवो अपि परमं स्थानं कैलास आख्यं चकारः समासाद्य भूतगणं विचकार यथा रुचि स्वर्गः त्रिविष्टपः मेरुशिखर उपरि कल्पितः तच्च स्थानं सुरेन्द्रस्य नानारत्नविराजितं समुद्रमथनात् प्राप्तः पारिजातः तरुत्तमः चतुर्दन्तः तथा नागः कामधेनुश्च कामदा उच्चैश्रवाः तथा अश्वः वै अप्सरसः तथा इन्द्रेण उपातम् अखिलं जातं वै स्वर्गभूषणं धन्वन्तरी चन्द्रमाश्च सागराच्च समुद्भवौ स्वर्गस्थितौ विराजेते देवो बहुगणैः वृतौ एवं सृष्टिः समुत्पन्ना त्रिविधा नृपसप्तमा देवतिर्यङ् मनुष्यादिभेदैः विविधकल्पिता अण्डजाः स्वेदजाश्चैव च उद्भिजाश्च जरायुजाः चतुर्भेदैः समुत्पन्ना जीवाः कर्मयुताः किल एवं सृष्टिं समासाद्य ब्रह्म विष्णुमहेश्वराः विहारं स्वेषु स्थानेषु चक्रुः सर्वे यथा ईप्सितम् एवं प्रवर्तिते सर्गे भगवान् प्रभुः अच्युतः महालक्ष्म्या समं तत्र चिक्रीड भुवने स्वखे एकस्मिन् समये विष्णुः वैकुण्ठे संस्थितः पुरा सुधा सिन्धुस्थितं द्वीपं सस्मार मणिमण्डितं यत्र दृष्ट्वा महामाया मन्त्रश्च आसादितः शुभः स्मृत्वा तां परमां शक्तिं श्रीभावं गमितो यथा यया यज्ञं कर्तुं मनश्चक्रे अम्बिकायाः रमापतिः उत्तीर्य भुवनात् तस्मात् समाहूय महेश्वरं ब्रह्माणं वरुणं शक्रं कुबेरं पावकं यमं वसिष्ठं कश्यपं दक्षं वामदेवं बृहस्पतिं संभारं कल्पयामास यज्ञार्थं स अतिविस्तरं महाविभव संयुक्तं सात्विकं च मनोहरं मण्डपं विदधं तत्र कारयामास शिल्पिभिः ऋद्विजः वरयामास 27 सुव्रतान् चितिं च कारयामास वेदिश्चैव सुविस्तराः प्रजेपु ब्राह्मणाः मन्त्रान् देव्याः बीजसमन्वितान् जुहुः ते हविः कामं विधिवत् परिकल्पिते कृते तु वितते होमे वाग् उवाच अशरीरिणी विष्णुं तदा समाभाष्य सुस्वरा मधुराक्षरा विष्णो त्वं भव देवानां हरे श्रेष्ठतमः सदा मान्यश्च पूजनीयश्च समर्थश्च सुरेषु अपि सर्वे त्वामर्चयिष्यन्ति ब्रह्माद्याः च स वासवाः प्रभविष्यन्ति भोः भक्त्या मानवाः भुवि सर्वतः वरदः त्वं च सर्वेषां भविता मानवेषु वै कामदः सर्वदेवानां परमः परमेश्वरः यज्ञ सर्वयज्ञेषु मुख्यः त्वं पूज्यः सर्वैश्च याज्ञिकैः त्वां जनाः पूजयिष्यन्ति वरदः त्वं भविष्यसि
श्रयिष्यन्ति च देवाः त्वां दानवैः अतिपीडिताः शरणं तु अंश सर्वेषां भविता पुरुषोत्तम पुराणेषु च सर्वेषु वेदेषु विततेषु च त्वं वै पूज्यतमः कामं कीर्तिः तव भविष्यति यदा यदा हि धर्मस्य ग्लानिर्भवति भूतले तदा अंशेन अवतीर्य आशु कर्तव्यं धर्मरक्षणम् अवताराः सुविख्याताः पृथिव्यां तव भागशः भविष्यन्ति दरायां वै माननीयाः महात्मनाम् अवतारेषु सर्वेषु नाना योनिषु माधव विख्यातः सर्वलोकेषु भविता मधुसूदन अवतारेषु सर्वेषु शक्तिः ते सहचारिणी भविष्यति मम अंशेन सर्वकार्यप्रसादिनी वाराही नारसिंही च नानाभेदैः अनेकदा नाना आयुधाः शुभाकाराः सर्व आभरणमण्डिताः ताभिः युक्तः सदा विष्णो सुरकार्याणि माधव साधयिष्यसि तत्सर्वं मद्दत्त वरदानतः तान् त्वया न अवमन्तव्याः सर्वदा गर्वलेशतः पूजनीयाः प्रयत्नेन माननीयाश्च सर्वथा नूनं ताः भारते खण्डे शक्तयः सर्वकामदाः भविष्यन्ति मनुष्याणां पूजिताः प्रतिमासु च तासां तव च देवेश कीर्तिः स्याद् अखिलेषु अपि द्वीपेषु सप्तसु अपि च विख्याता भुविमण्डले ताश्च त्वां वै महाभागा मानवाः भुविमण्डले अर्चयिष्यन्ति वाञ्छार्थं स कामाः सततं हरे अर्चासु च उपहारैश्च नानाभावसमन्विताः पूजयिष्यन्ति वेदोक्तैः मन्त्रैः नामजपैः तथा महिमा तव भूर्लोके स्वर्गे च मधुसूदन पूजनात् देवदेवेश वृद्धिं येषति मानवैः व्यास उवाच इति दत्त्वा वरान्वाणी वीररामसखा सम्भवा भगवानपि प्रीतात्मा हि अभवत् श्रवणादिव समाप्य विधिवत् यज्ञं भगवान् हरिरीश्वरः विसर्जयित्वा तान् देवान् ब्रह्मपुत्रान् मुनीन् अथ जगाम अनुचरैः सार्धं वैकुण्ठं गरुडध्वजः स्वानि स्वानि च धिष्ण्यानि पुनः सर्वे सुराः ततः मुनयः विस्मिताः वार्तां कुर्वन्तः ते परस्परं ययुः प्रमुदिताः कामन् स्व आश्रमान् पावनान् अथ श्रुत्वा वाणीं परमशिवदां व्योमजां श्रोत्ररम्यां सर्वेषां वै प्रकृतिविषये भक्तिभावश्च जातः चक्रुः सर्वे द्विजमुनिगणाः पूजनं भक्तियुक्ताः तस्याः कामं निखिलफलदं च आगमोक्तं मुनीन्द्राः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे अम्बिका मखस्य विष्णुना अनुष्ठानवर्णनं नाम त्रयोदशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। चतुर्दशोऽध्यायः जनमेजय उवाच श्रुतो वै हरिणा क्लुप्तः यज्ञः विस्तरतो द्विज महिमानं तथा अम्बायाः वद विस्तरतो मम श्रुत्वा देव्याः चरितं वै कुर्वे मखम् अनुत्तमं प्रसादात्थव विप्रेन्द्र भविष्यामि च पावनः। व्यास उवाच शृणुराजन् प्रवक्ष्यामि देव्याः चरितमुत्तमम् इतिहासं पुराणं च कथयामि सुविस्तरं कोसलेषु नृपश्रेष्ठः सूर्यवंशसमुद्भवः पुष्यपुत्रः महातेजाः ध्रुवसन्धिः इति स्मृतः धर्मात्मा सत्यसन्धश्च वर्णाश्रमहितेरतः अयोध्यायां समृद्धायां राज्यं चक्रे शुचिव्रतः ब्राह्मणाः क्षत्रियाः वैश्याः शूद्राश्च अन्ये तथा द्विजाः स्वां स्वां वृत्तिं समास्थाय तद्राज्ये धर्मतः अभवन् न चौराः पिशिना धूर्ताः तस्य राज्ये च कुत्रचित् दम्भाः कृतघ्नाः मूर्खाश्च वसन्ति किल मानवाः एवं वैवर्तमानस्य नृपस्य कुरुसत्तम द्वे पत्न्यौ रूपसम्पन्ने हि आसतुः कामभोगदे मनोरमा धर्मपत्नी सुरूपा अतिविचक्षणा लीलावती द्वितीया च सापि रूपगुणान्विता विजहार सपत्नीभ्यां गृहेषु उपवनेषु च क्रीडा गिरौ दीर्घिकासु सौदेषु विविधेषु च मनोरमा शुभे काले शुशुभे पुत्रमुत्तमं सुदर्शन अभिधं पुत्रं राजलक्षणसंयुतं लीलावती अपि तत्पत्नी मासेन एकेन भामिनी सुशुभे सुन्दरं पुत्रं शुभे पक्षे दिने तथा चकार नृपतिः तत्र जातकर्मादिकं द्वयोः ददौ दानानि विप्रेभ्यः पुत्रजन्म प्रमोदितः प्रीतिं तयोः समां राजा चकार सुतयोः नृपः चकार सौहार्देषु अन्तरं न कदाचन चूडाकर्म तयोः चक्रे विधिना नृपसप्तमः यथा विभवं एव असौ प्रीतियुक्तः परन्तपः कृतचूडौ सुतौ कामं जगृतुको नृपतेः मनः क्रीडमानौ उभौ कान्तौ लोकानाम् अनुरञ्जकौ
तयोः सुदर्शनः ज्येष्ठः लीलावत्याः सुतशुभः शत्रुजित् संज्ञकः कामं चाटुवाक्यः बभूवः नृपतेः प्रीतिजनकः मञ्जुवाक्यचारुदर्शनः प्रजानां वल्लभः सः अभूत् तथा मन्त्रिजनस्य वै यथा तस्मिन् नृपः प्रीतिं चकार गुणयोगतः मन्दभाग्यात् मन्दभावः न तथा वै सुदर्शने एवं गच्छति काले तु ध्रुवसन्धिः नृपोत्तमः जगाम वनमध्ये असौ मृगया अभिरतः सदा निघ्नन् मृगान् रुरोन् कम्बून् सूकरान् गवयान् शशान् महिषान् शरभान् खड्गान् चिक्रीड नृपतिः वने क्रीडमाने नृपे तत्र वने घोरे अतिदारुणे उदतिष्ठत् कुञ्जात् तु सिंहः परमकोपनः राज्ञा शिलीमुखेन आदौ विद्धः क्रोधवशं गतः दृष्ट्वा अग्रे नृपतिं सिंहः ननाद मेघनिस्वरः कृत्वा च ऊर्ध्वं सलाङ्गूलं प्रसारित बृहत्सटः हन्तुं नृपतिम् आकाशात् उत्पपात अतिकोपनः नृपतिः तरसा वीक्ष्य ददार असिं करे तदा वामे चर्मसम् आदाय स्थितः सिंहैव अपरः सेवकाः तस्य ये सर्वे ते अपि बाणान् पृथक् पृथक् अमुञ्चन् कुपिताः कामं सिंह उपरि रुषान्विताः हाहाकारः महानासीत् सम्प्रहारश्च दारुणः उत्पपात ततः सिंहः नृपस्य उपरि दारुणः तं पतन्तं समालोक्य खड्गेन अभ्यहनत् नृपः सः अपि क्रूरैः नखाग्रैश्च तत्र आगत्य विदारितः सः नखैः आगतः राजा पपात च ममार वै चुक्रुषुः सैनिकाः ते तु निजग्नुः विशिकैः तदा मृतः सिंहः अपि तत्रैव भूपतिश्च तथा मृतः सैनिकैः मन्त्रिमुख्याश्च तत्र आगत्य निवेदिताः परलोकगतं भूपं श्रुत्वा ते मन्त्रिसत्तमाः संस्कारं कारयामासुः गत्वा तत्र वनान्तिके परलोकक्रियां सर्वां वसिष्ठः विधिपूर्वकं कारयामास तत्र एव परलोकसुखावहं प्रजाः प्रकृतयः चैव वसिष्ठश्च महामुनिः सुदर्शनं नृपं कर्तुं मन्त्रं चक्रुः परस्परं धर्मपत्नी सुतः शान्तः पुरुषश्च सुलक्षणः अयं नृपासन अर्हश्च हि अब्रुवन् मन्त्रिसत्तमाः वसिष्ठोऽपि तथा एव आह योग्यः अयं नृपतेः सुतः बालो अपि धर्मवान् राजा नृपासनमिह अर्हति कृते मन्त्रे मन्त्रविद्यैः युधाजित् नाम पार्थिवः तत्र आजगाम तरसा श्रुत्वा तु उज्जयिनीपतिः मृतं जामातरं श्रुत्वा लीलावत्याः पिता तथा तत्र आजगाम त्वरितः दौहित्र प्रियकाम्यया वीरसेनः तथा आयातः सुदर्शनहित इच्छया कलिङ्गाधिपतिः चैव मनोरम पिता नृपः उभौ तौ सैन्यसंयुक्तौ नृपौ साधुसंस्थितौ चक्रुतुः मन्त्रिमुख्यैः तैः मन्त्रं राज्यस्य कारणात् युधाजित्तु तदा पृच्छत् ज्येष्ठः कः सुतयोः द्वयोः राज्यं प्राप्नोति ज्येष्ठः वै न कनीयान् कदाचन वीरसेनोऽपि तत्र आह धर्मपत्नी सुतः किल राज्यार्हः स यथा राजन् शास्त्रज्ञभ्यः मया श्रुतं युधाजित् पुनराह इदं ज्येष्ठो अयं च सदा यथा गुणैः राजलक्षणसंयुक्तः न तथा अयं सुदर्शनः विवादः अत्र सुसम्पन्नः नृपयोः तत्र लुब्धयोः कः सन्देहमपाकर्तुं क्षमः स्यात् अतिसङ्कटे युधाजित् मन्त्रिणः प्राह यूयं सर्वार्थपराः किल सुदर्शनं नृपं कृत्वा धनं भोक्तुं किल इच्छत युष्माकं तु विचारो अयं मया ज्ञातः तथा इङ्गितैः शत्रुजित् सबलः तस्मात् सम्मतः वः नृपासने मयि जीवति कः कुर्यात् कनीयांसं नृपं किल त्यक्त्वा ज्येष्ठं गुणार्हं च सेनया च समन्वितं नूनं युद्धं करिष्यामि तस्मिन् खड्गस्य मेदिनी धारया च द्विधा भूयात् युष्माकं तत्र काकता वीरसेनः तु तच्छ्रुत्वा युधाजितम् अभाषत बालौ द्वौ सदृशप्राज्ञौ को भेदः अत्र विचक्षण एवं विवादमानौ तं संस्थितौ नृपति तदा प्रजाश्च ऋषयश्चैव बभूवुः व्यग्रमानसाः समाजग्मुः सामन्ताः ससैन्याः क्लेशतत्पराः विग्रहं च अभिकाङ्क्षन्तः परस्परम् अतन्द्रिताः निषादाः हि आयुः तत्र शृङ्गवेरपुर आश्रयाः राज्यद्रव्यम् अपाहर्तुं मृतं श्रुत्वा महीपतिं पुत्रौ च बालकौ श्रुत्वा विग्रहं च परस्परं
चोराः तत्र समाजग्मुः देशदेशान्तरात् अपि सम्मर्दः तत्र सञ्जातः कलहे समुपस्थिते युधाजित् वीरसेनश्च युद्धकामो बभूवतुः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे युधाजित् वीरसेनयोः युद्धार्थं सज्जीभवनं नाम चतुर्दशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पञ्चदशोऽध्यायः। व्यास उवाच संयुगे च सति तत्र भूपयोः आहवाय समुपात्त शस्त्रयोः क्रोधलोभवश्योः समं ततः सम्बभूव तुमुलः तु विमर्दः संस्थितः स समरे धृतचापः पार्थिवः पृथुलबाहुयुधाजित् संयुतः स्वबलवाहनादिकैः आहवाय कृतनिश्चयः नृपः वीरसेनयिक सैन्यसंयुतः क्षात्रधर्मम् अनुसृत्य सङ्गरे पुत्रिका आत्मजहिताय पार्थिवः संस्थितः सुरपतेः समतेजाः स बाणवृष्टिं विससर्ज पार्थिवः युधाजितं वीक्ष्य रणे स्थितं च गिरिं तडित्वान्निव तोयवृष्टिभिः क्रोधान्वितः सत्यपराक्रम असौ तं वीरसेनः विशिकैः शिलाशितैः समावृणोत् आशुगमैः अजिह्मगैः चिच्छेदबाणैश्च चिलीमुखानसौ तेनैव मुक्तान् अतिवेगपातिनः गजरथतुरगाणां सम्बभूव अतियुद्धं नरमुनिसङ्गैः वीक्षितं च अतिघोरं विहगवृन्दैः आवृतं व्योम सद्यः पिशितम् अशितुकामैः काकगृध्रादिभिश्च तत्र अद्भुता चतज सिन्धुर्वाह घोरा वृन्देभ्यः एव गजवीरतुरङ्गमाणा त्रास आवहा नयनमार्गगता नराणां पापात्मनां रविज मार्गभव इव कामं कीर्णानि भिन्नपुलिने नरमस्तकानि केशावृतानि च बिभान्ति यथैव सिन्धौ तुम्बीफलानि विहितानि विहर्तुकामैः बालैः यथा रविसुताप्रभवैश्च नूनं वीरमृतं भुवि गतं पतितं रथात्मै कृद्रः फलार्थम् उपरि भ्रमतीति मन्ये जीवो अपि असौ निजशरीरमवेक्ष्य कान्तं काङ्क्षति अहो अतिविवशः अपि पुनः प्रवेष्टुम् आजौ हतः अपि नृवरसुविमानरूढः स्व अङ्के स्थितं सुरवधूं प्रवदति अभीष्टं पश्य अधुना मम शरीरमिदं पृथिव्यां बाणाहतं निपतितं करभोरुकान्तम् एको हतस्तु निपुणैव गत अन्तरिक्षं देवाङ्गनां समधिगम्य युतः विमाने तावत् प्रियाहुतवगेषु समर्प्य देहं जग्राह कान्तमबलां सबला स्वकीया युद्धे मृतौ च सुभटौ दिवि सङ्गतौ तौ अन्योन्यशस्त्रनिहतौ सह सम्प्रयातौ तत्रैव जग्नतुः अलं परम आहित अस्त्रौ एका अप्सरः अर्थविहितौ कलहाकुलौ च कश्चिद्युवा समधिगम्य सुराङ्गनां वै रूपाधिकां गुणवतीं किल भुक्तियुक्तः स्वीयान् गुणान् प्रविततान् प्रवदन् तदा असौ तां प्रेमदामनुचकार च योगयुक्तः भौमं रजो अतिविततं दिवि संस्थितं च रात्रिं चकार तरणिं च समावृणोत्यत् मग्नं तदैव रुधिराम्बुनिधौ अकस्मात् प्रादुर्बभूव रविः अपि अतिकान्ति युक्तः कश्चिद्गदस्तु गगनं किल देवकन्यां सम्प्राप्य चारुवदनां किल भुक्तियुक्ता न अङ्गीचकार चतुरः व्रतनाशभीतः यास्यति अयं मम वृता हि अनुकूलशब्दः
संग्रामे संवृते तत्र युधाजित् पृथ्वीपतिः जगानवीरसेनं तं बाणैः तीव्रैः सुदारुणैः निगतः स पपात उर्व्यां छिन्नमूर्धा महीपतिः प्रभग्नं तद्बलं सर्वं निर्गतं च चतुर्दिशं मनोरमाहतं श्रुत्वा पितरं रणमूर्धनि भयत्रस्तात् सञ्जाता पितुः वैरम् अनुस्मरन् हनिष्यति युधाजित्वै पुत्रं मम दुराशयः राज्यलोभेन पापात्मा सा इति चिन्तापरा अभवत्। किं करोमि क्व गच्छामि पिता मे निहतोरणे भर्ता चापि मृतो अद्य एव पुत्रो अयं मम बालकः लोभः अतीव च पापिष्टः तेन कः न वशीकृतः किं न कुर्यात् तद् आविष्टः पापं पार्थिवसत्तमः पितरं मातरं भ्रातॄन् गुरून् स्वजन बान्धवान् हन्ति लोभसमाविष्टः जनः न अत्र विचारणा अभक्षय भक्षणं लोभात् अगम्यागमनं तथा करोति किल तृष्णार्थः धर्मत्यागं तदा पुनः न सहायो अस्ति मे कश्चित् नगरे अत्र महाबलः यद आधारे स्थिता च अहं पालयामि सुतं शुभं हते पुत्रे नृपेण अद्य किं करिष्यामि अहं पुनः न मे त्राता अस्ति भुवने येन वै सुस्थिता हि अहं सापि वैरयुता कामं सपत्नी सर्वदा भवेत् लीलावती न मे पुत्रे भविष्यति दयावती युधाजिति समायाते न मे निस्सरणं भवेत् ज्ञात्वा बालं सुतं सः अद्य कारागारं नयिष्यति श्रूयते हि पुरेन्द्रेण मातुः गर्भगतः शिशुः क्रन्तितः सप्तदा पश्चात् कृताहाते सप्तदा प्रविश्य च उदरं मातुः करे कृत्वा अल्पकं पविं एकोनपञ्चाशदपि ते अभवत् मरुतः दिवि सपत्न्यै गरलं दत्तं सपत्न्या नृपभार्यया गर्भनाशार्थमुद्दिश्य पुरा एतद्वै मया श्रुतं जातस्थो बालकः पश्चात् देहे विषयुतः किल तेन असौ सगरः नाम विख्यातः भुविमण्डले जीवमानो अथ भर्ता वै कैकेय्या नृपभार्यया रामः प्रव्राजितः ज्येष्ठः मृतः दशरथः नृपः मन्त्रिणः तु अवशाः कामं ये मे पुत्रं सुदर्शनं राजानं कर्तुकामा वै युधाजित् वशगाः च ते न मे भ्राता यथाशूरः यो मां बन्धात् प्रमोचयेत् महत् कष्टं च सम्प्राप्तं मया वै दैवयोगतः उद्यमः सर्वथा कार्यः सिद्धिः दैवात् हि जायते उपायं पुत्र रक्षार्थं करोमि अद्य त्वरान्विता इति संचिन्त्य सा बाला विदल्लं च अतिमानिनं निपुणं सर्वकार्येषु चिन्त्यं मन्त्रिवरोत्तमं समाहूयतम् एकान्ते प्रोवाच बहुदुःखिता गृहीत्वा बालकं हस्ते रुदति दीनमानसा पिता मे निगतः संख्ये पुत्रो अयं बालकः तथा युधाजित् बलवान् राजा किं विधेयं वदस्व मे तामुवाच विदल्लः असौ न अत्र स्थातव्यम् एव च गमिष्यामः वने कामं वाराणस्याः पुनः किल तत्र मे मातुलः श्रीमान् वर्तते बलवत्तरः सुबाहुः इति विख्यातः रक्षिता च भविष्यति युधाजिद्दर्शन उत्कण्ठमनसा नगरात् बहिः निर्गत्य रथमारुह्य गन्तव्यं न अत्र संशयः इत्युक्ता तेन सा राज्ञी गत्वा लीलावतीं प्रति उवाच पितरं द्रष्टुं गच्छामि अद्य सुलोचने इत्युक्त्वा रथमारुह्य सैरन्ध्री संयुता तदा विदल्लेन च संयुक्ता निःसृता नगरात् बहिः त्रस्ता हि आर्ता अतिकृपणा पितुः शोकसमाकुला दृष्ट्वा युधाजितं भूपं पितरं गतजीवितं संस्कार्य च त्वरया युक्ता वेपमाना भयाकुला दिनद्वयेन सम्प्राप्ता राज्ञी भागीरथी तटम् निषादैः लुण्ठिता तत्र गृहीतं सकलं वसु रथञ्चापि गृहीत्वा ते निर्गता दस्यवः शठाः रुदती सुतमादाय चारुवस्त्रमनोरमा निर्ययौ जाह्नवीतीरे सैरन्ध्री करलम्बिता आरुह्य च भयाशीघ्रम् उडुपं सा भयाकुला तीर्त्वा भागीरथीं पुण्यां ययौ त्रिकूटपर्वतं भारद्वाज आश्रमं प्राप्ता त्वरया च भयाकुला संवीक्ष्य तापसान् तत्र सञ्जाता निर्भया तदा मुनिना सा ततः पृष्टा कासी कस्य परिग्रहः कष्टेन अत्र कथं प्राप्ता सत्यं ब्रूहि शुचिस्मिते देवी वा मानुषी वा असि बालपुत्रा वने कथं राज्यभ्रष्टेव वामोरो भासि त्वं कमलेक्षणे एवं सा मुनिना पृष्टा न उवाच वरवर्णिनी रुदती दुःखसन्तप्ता विदल्लं च समादिशत् विदल्लः तम् उवाच इदं ध्रुवसन्धिः नृपोत्तमः तस्य भार्या धर्मपत्नी नाम्ना च इयं मनोरमा सिंहेन निहतः राजा सूर्यवंशी महाबलः पुत्रो अयं नृपतेः तस्य नाम्ना चैव सुदर्शनः अस्या पिता अतिधर्मात्मा दौहित्रार्थं नृपेरदे
युधाजिद्भय संत्रस्ता संप्राप्ता विजने वने त्वामेव शरणं प्राप्ता बालपुत्रा नृपात्मजा त्राता भव महाभाग त्वम् अस्याः मुनिसत्तम आर्तस्य रक्षणे पुण्यं यज्ञाधिकम् उदाहृतं उदाहृतं भयत्रस्तस्य दीनस्य विशेषफलदं स्मृतम्। ऋषिरुवाच निर्भयावस कल्याणी पुत्रं पालय सुव्रते न ते भयं विशालाक्षी कर्तव्यं शत्रुसम्भवं पालयस्व सुतं कान्तं राजा ते अयं भविष्यति न अत्र दुःखं तथा शोकः कदाचित् सम्भविष्यति। व्यास उवाच इत्युक्ता मुनिना राज्ञी स्वस्था सा बभूवः उटजे मुनिना दत्ते वीतशोका तदा अवसत् सैरन्द्री सहिता तत्र विदल्लेन च संयुता सुदर्शनं पालयाना न्यवसत् सा मनोरमा। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे मनोरमया भारद्वाज आश्रमं प्रति गमनं नाम पञ्चदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षोडशोऽध्यायः। व्यास उवाच युधाजित्तु अथ सङ्ग्रामात् गत्वा अयोध्या महाबलः मनोरमां च पप्रच सुदर्शन जिगांसया सेवकान् प्रेषयामास क्व गता इति मुहुर्वदन् शुभे दिने अथ दौहित्रं स्थापयामास च आसने मन्त्रिभिश्च वशिष्ठेन मन्त्रैः अथर्वणैः शुभैः अभिषिक्तं च सम्पूर्णैः कलशैः जलपूरितैः बेरिशङ्खनिनादैश्च तुर्याणां च अथ निस्वनैः उत्सवस्तु नगर्यां वै सम्बभूव कुरुद्वः विप्राणां वेदपाठैश्च वन्दिनां स्तुतिभिः तथा अयोध्यामुदिता इव आसीत् जयशब्दैः सुमङ्गलैः हृष्टपुष्टजनाकीर्णा स्तुतिवादित्रनिस्वना नवे तस्मिन् महीपाले पुः बभौ नूतनेव सा केचित् साधुजना ये वै चक्रुः शोकं गृहे स्थिताः सुदर्शनं विचिन्त्य अद्य क्व गतः असौ नृपात्मजः मनोरमा अतिसाध्वी सा क्व गता सुतसंयुता पिता अस्याः निगतः संख्ये राज्यलोभेन वैरिणा इति एवं चिन्त्यमानाः ते साधवः समबुद्धयः तिष्ठन् दुःखिताः तत्र शत्रुजित् वशवर्तिनः। युधाजिदपि दौहित्रं स्थापयित्वा विधानतः राज्यं च मन्त्रिसात् कृत्वा चलितः स्वांपुरीं प्रति। श्रुत्वा सुदर्शनं तत्र मुनीनाम् आश्रमे स्थितं हन्तुकामः जगाम आशु चित्रकूटं च पर्वतं निषाद अधिपतिं शूरं पुरस्कृत्य बल अभिदं दुर्दर्श आख्यम् अगात आशु शृङ्गवेरपुराधिपम्। श्रुत्वा मनोरमा तत्र बभूव अधिसुदुःखिता आगच्छन्तं बालपुत्रा भयार्ता सैन्यसंयुतं तम् उवाच अतिशोकार्ता मुनिं सा अश्रुविलोचना किं करोमि क्व गच्छामि युधाजित् सम् उपस्थितः पिता मे निगतः अनेन दौहित्रः भूपतिः कृतः सुतं मे हन्तुकामः अत्र सम् आयाति बलान्वितः। पुरा श्रुतं मया स्वामिन् पाण्डवा वने स्थिताः मुनीनाम् आश्रमे पुण्ये पाञ्चाल्या सहिताः तदा गतास्ते मृगयां पार्ताः भ्रातरः पञ्च एव ते द्रौपदी संस्थिता तत्र मुनीनाम् आश्रमे शुभे धौम्यः अत्रि गालवः पैलः जाबालिः गौतमः भृगुः च्यवनश्च अत्रिगोत्रश्च कण्वश्चैव जतुः क्रतुः वीतिहोत्रः सुमन्तुश्च यज्ञदत्तः अथ वत्सलः राशासनः कुहोडश्च यवक्रीः यज्ञकृत् क्रतुः एते च अन्ये च मुनयः भारद्वाजादेः शुभाः वेदपाठयुताः सर्वे संस्थिताः च आश्रमे स्थिताः दासीभिः सहिताः तत्र याज्ञसेनी स्थिता मुने आश्रमे चारु सर्वाङ्गी निर्भया मुनिसंवृते पार्ताः मृग अनुगाः तावत् प्रयाताश्च वनात्वनं धनुर्बाणधरा वीराः पञ्च वै शत्रुतापनाः तावत् सिन्धुपतिः श्रीमान् मार्गस्थः बलसंयुतः आगतश्च आश्रम अभ्यासे श्रुत्वा तो निगमध्वनिं श्रुत्वा वेदध्वनिं राजा मुनीनां भावितात्मना उत्तताररथात्तोर्णं दर्शन आकाङ्क्ष्या नृपः यदा निरगमः तत्र भृत्यद्वयसमन्वितः वेदपाठयुतान् वीक्ष्य मुनीन् उद्यमसंस्थितः कृत अञ्जलिपुटः स्वामिन् संस्थितः अथ जयत्रथः आश्रमे मुनिभिः जुष्टे भूपतिः संविवेशः तत्र उपविष्टं राजानं द्रष्टुकामाः स्त्रियः तदा आयेयुः मुनिभार्याश्च
कः अयम् इति अब्रुवन् नृपं तासां मध्ये वरारोहा याज्ञसेने समागता जयद्रथेन दृष्टा सा रूपेण श्रीः इवापरा तां विलोक्य असितपाङ्गीं देवकन्यामिवापरां पप्रच्छ नृपतिः दौम्यं का इयं श्यामा वरानना भार्या कस्य सुता कस्य नाम्ना का वरवर्णिनी रूपलावण्यसंयुक्ता शची इव वसुधा वसुधां गता बर्बूलवन मध्यस्था लवङ्गलतिका यथा राक्षसी वन्दगानूनं रम्भा इव आभाति भामिनी सत्यं वद महाभाग कस्या इयं वल्लभा अबला राजपत्नीव च आभाति न एषा मुनिवधूः द्विज धौम्योवाच पाण्डवानां प्रिया भार्या द्रौपदी शुभलक्षणा पाञ्चाली सिन्धुराजेन्द्र वसति अत्र वराश्रमे जयद्रथ उवाच क्व गता पाण्डवाः पञ्चशूराः सम्प्रति विश्रुताः वसन्ति अत्र वने वीराः वीतशोकाः महाबलाः धौम्योवाच मृगयार्थं गताः पञ्चपाण्डवाः रथसंस्थिताः आगमिष्यन्ति मध्याह्ने मृगान् आदाय पार्थिवाः तच्छ्रुत्वा वचनं तस्य उदतिष्ठतसौ नृपः द्रौपदी सन्निधौ गत्वा प्रणम्य इदम् उवाचः कुशलं ते वरारोहे क्व गताः पतयश्च ते 11 गतानि अद्य वर्षाणि च वने किल द्रौपदी तु तदा उवाच स्वस्ति ते अस्तु नृपात्मज विश्रमस्व आश्रम अभ्यासे क्षणात् आयान्ति पाण्डवाः एवं ब्रुवन्त्यां तस्यां तो लोभाविष्टः स भूपतिः जहार द्रौपदीं वीरः अनादृत्य मुनिसत्तमान् कस्यचित् नैव विश्वासः कर्तव्यः सर्वथा बुधैः कुर्वन् दुःखमवाप्नोति दृष्टान्तस्तु अत्र वै बलिः वैरोचनसुतः श्रीमान् धर्मिष्ठः सत्यसङ्गरः यज्ञकर्ता च दाता च शरण्य साधुसम्मतः न अधर्मे निरतः क्वापि प्रह्लादस्य च पौत्रकः 19 यज्ञान् वै स चकार स दक्षिणान् सत्त्वमूर्तिः सदा विष्णुः सेव्यः स योगिनामपि निर्विकारो अपि भगवान् देवकार्यार्थसिद्धये कश्यपात् च समुद्भूतः विष्णुः कपटवामनः राज्यं चलेन कृतवान् महीं चैव स सागराम् सः अभवत् सत्यवाक् राजा बलिः वैरोचनिः तदा कपटं कृतवान् विष्णुः इन्द्रार्थं तु मया श्रुतम् अन्यः किं न करोति एवं कृतं वै सत्त्वमूर्तिना वामनं रूपमास्थाय यज्ञपातं चिकीर्षता न च विश्वसितव्यं वै कदाचित् केनचित् तथा लोभः चेतसि चेत् स्वामिन् कीदृक् पापकृतं भयं लोभ आहताः प्रकुर्वन्ति पापानि प्राणिनः किल परलोकात् भयं नास्ति कस्यचित् कर्हिचित् मुने मनसा कर्मणा वाचा परस्व आदानहेतुतः प्रपतन्ति नराः सम्यक् लोभ उपगतचेतसः देवान् आराध्य सततं वाञ्छन्ति च धनं नराः न देवाः तत्करे कृत्वा समर्थाः दातुमञ्जसा अन्यस्य आनीयते वित्तं प्रयच्छन्ति मनीषितं वाणिज्येन अथ दानेन चौर्येणापि बलेन वा विक्रयार्थं गृहीत्वा च धान्यवस्त्रादिकं बहु देवान् अर्चयते वैश्यः महरुद्धिः मे भवेतिति न अत्र किं परवित्त इच्छा वाणिज्येन परन्तप ग्रहणकाले तु सम्प्राप्ते महर्गं चापि काङ्क्षति एवं हि प्राणिनः सर्वे परस्व आदानतत्पराः वर्तन्ते सततं ब्रह्मन् विश्वासः कीदृशः पुनः वृथा तीर्थं वृथा दानं वृथा अध्ययनमेव च लोभमोह आवृतानां वै कृतं तद् अकृतं भवेत् तस्मादेन महाभाग विसर्जय गृहं प्रति स पुत्राः अहं वसिष्यामि जानकीवत् द्विजोतम इत्युक्तः असौ मुनिः तावत् गत्वा युधाजितं नृपम् उवाच वचनं राज्ञे भारद्वाजः प्रतापवान् गच्छ राजन् यथा कामं स्वपुरं नृपसत्तम न
मनोरमा अभ्येति बालपुत्रासु दुःखिता युधाजितुवाच मुने मुञ्च हठं सौम्य विसर्जय मनोरमा न च अस्यामि अहं मुक्त्वा नेष्यामि अद्य बलात् पुनः। ऋषिरुवाच नयसु यदि शक्तिस्ते बलेन अद्य मम आश्रमात् विश्वामित्रः यथा धेनुं वसिष्ठस्य मुनेः पुरा। इति श्रीमद्भागवते देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे युधाजित् भारद्वाजयोः संवादवर्णनं नाम षोडशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तदशोऽध्यायः। व्यास उवाच इति आकर्ण्य वचस्तस्य मुनेः तत्र अवनीपतिः मन्त्रिवृद्धं समाहूय पप्रच्छ तमतन्त्रितः किं कर्तव्यं सुबुद्धे अत्र मया अद्य वद सुव्रत बलात् नयामि तां कामं स पुत्रान् च सुभाषिणीं रिपुः अल्पोऽपि न उपेक्ष्यः सर्वथा शुभमिच्छता राजयष्मा इव संवृद्धः मृत्यवे परिकल्पयेत् न अत्र सैन्यं न योद्धा अस्ति यः माम् अत्र निवारयेत् गृहीत्वा हन्ति तं तत्र दौहित्रस्य रिपुं किल निष्कण्टकं भवेत् राज्यं यतामि अद्य बलात् अहं हते सुदर्शने नूनं निर्भयो असौ भवेतिति प्रधान उवाच साहसं न हि कर्तव्यं श्रुतं राजन् मुनेः वचः विश्वामित्रस्य दृष्टान्तः कथितः तेन मारिष पुरा गादिसुतः श्रीमान् विश्वामित्रः अतिविश्रुतः विचरन् सः नृपश्रेष्ठः वचिष्ठ आश्रमम् अभ्यगात् नमस्कृत्य च तं राजा विश्वामित्रः प्रतापवान् उपविष्टः नृपश्रेष्ठः मुनिना दत्तविष्टरः निमन्त्रितः वसिष्ठेन भोजनाय महात्मना स सैन्यश्च स्थितः राजा गादिपुत्रः महायशः नन्दिन्या आसादितं सर्वं भक्ष्य भोज्यादिकं च यत् भुक्त्वा राजा स सैन्यश्च वाञ्छितं तत्र भोजनं प्रतापं तञ्च नन्दिन्याः परिज्ञाय स पार्थिवः ययाचे नन्दिनीं राजा वसिष्ठ मुनिसत्तमं विश्वामित्र उवाच मुने धेनुसहस्रं ते घटोद्नीनां ददामि अहं नन्दिनीं देहि मे धनुं प्रार्थयामि परन्तप। वसिष्ठ उवाच होमधेनुः इयं राजन् न ददामि कथञ्चन सहस्रं चापि धेनूनां तव इदं तव तिष्ठतु। विश्वामित्र उवाच अयुतं वा लक्षं वा ददामि मनसा ईप्सितं देहि मे नन्दिनीं साधो ग्रहीष्यामि बलात् तथा। वसिष्ठ उवाच कामं गृहाण नृपते बलात् अद्य यथा रुचि न अहं ददामि ते राजन् स्व इच्छया नन्दिनीं गृहात्। तच्छ्रुत्वा नृपतिः भूयान् आदिदेश भृत्यान् आदिदेश महाबलान् नयध्वं नन्दिनीं धेनुं बलदर्पसु संस्थिताः ते भृत्याः जगृहुः तां तु हठात् आक्रम्य यन्त्रितां वेपमाना मुनिं प्राह सुरभिः सा अश्रुलोचना मुने त्यजसि मां कस्मात् कर्षयन्ति सुयन्त्रितां। मुनिः तां प्रत्युवाच इदं त्यजे न अहं सुदुग्धदे बलान्नयति राजा असौ पूजितो अद्य मया शुभे किं करोमि न इच्छामि त्यक्तुं त्वां मनसा किल। इत्युक्त्वा मुनिना धेनुः क्रोधयुक्ता बभूवः हंभारवं चकार आशु क्रूरशब्दं सुदारुणम् उद्गताः तत्र देहात् दैत्याः घोरतराः तदा स आयुधाः तिष्ठ तिष्ठ इति ब्रुवन्तः कवच आवृताः सैन्यं सर्वं हतं तैः तु नन्दिनी प्रतिमोचिता एकाकी निर्गतः राजा विश्वामित्रः अतिदुःखितः हन्तपापः अतिदीनात्मा निन्दन् छात्रबलं महत् भ्रामं बलं दुराराध्यं मत्वा तपसि संस्थितः तप्त्वा बहूनि वर्षाणि तपो घोरं महावने ऋषित्वं प्राप गाधेयः त्यक्त्वा शास्त्रं विधिं पुनः तस्मात् त्वमपि राजेन्द्र मा कृता वैरमद्भुतं कुलनाशकरं नूनं तापसैः सह संयुगं मुनिवर्यं व्रज अद्य त्वं समाश्वास्य तपोनिधिं सुदर्शनो अपि राजेन्द्र तिष्ठतु अत्र यथा सुखं बालो अयं निर्धनः किं ते करिष्यति नृप अहितं वृथा ते वैरभावः अयम् अनाथे दुर्बले शिशौ दया सर्वत्र कर्तव्या दैवाधीनम् इदं जगत् ईर्ष्यया किं नृपश्रेष्ठ यद्भावं तद्भविष्यति यद्भाव्यं तद्भविष्यति वज्रं तृणायते राजन् दैवयोगात् न संशयः तृणं वज्रायते क्वापि समये दैवयोगतः शशकः हन्ति शार्दूलं मशकः वै तथा गजं साहसं मुञ्च मेधाविं कुरु मे वचनं हितं। व्यास उवाच तच्छ्रुत्वा वचनं तस्य युधाजित् नृपसत्तमः प्रणम्य तं मुनिं मूर्ध्ना जगाम स्वपुरं नृपः मनोरमापि स्वस्था अभूत् आश्रमे तत्र संस्थिता पालयामास पुत्रं तं सुदर्शनं
ऋतव्रतं दिने दिने कुमारः असौ जगाम उपचयं ततः मुनिबालगतः क्रीडन् निर्भयः सर्वतः शुभः एकस्मिन् समये तत्र विदल्लं समुपागतं क्लीब इति मुनिपुत्रः तम् आमन्त्रयत् तदन्तिके सुदर्शनः तु तच्छ्रुत्वा ददार एकाक्षरं स्फुटम् अनुस्वारयुतं तच्च प्रोवाचापि पुनः पुनः अनुस्वार अयुतं तच्च प्रोवाच अपि पुनः पुनः बीजं वै कामराजाख्यं गृहीतं मनसा तदा जजाप बालकः अत्यर्थं धृत्वा चेतसि सादरं भावियोगात् महाराज कामराजाख्यम् अद्भुतं स्वभावेन एव तेन इत्थं गृहीतं बालकेन वै तदा असौ पञ्चमे वर्षे प्राप्य मन्त्रमनुत्तमं ऋषिच्छन्दः विहीनं च न्यासविवर्जितं प्रजपन् मनसा नित्यं क्रीडति अपि स्वपिति अपि विसस्मार न तं मन्त्रं ज्ञात्वा सारम् इति स्वयं वर्षे एकादशे प्राप्ते कुमारः असौ नृपात्मजः मुनिना च अपि उपनीतः अथ वेदम् अध्यापितः तथा धनुर्वेदं तथा स अङ्गं नीतिशास्त्रं विधानतः अभ्यस्ताः स कलाः विद्याः तेन मन्त्रबलादिव कदाचित् सः अपि प्रत्यक्षं देवी रूपं ददर्शः रक्ताम्बरं रक्तवर्णं रक्तसर्वाङ्गभूषणं गरुडे वाहने संस्थां वैष्णवीं शक्तिमद्भुतां दृष्ट्वा प्रसन्नवदनः स बभूव नृपात्मजः वने तस्मिन् स्थितः सः अत सर्वविद्यार्थतत्त्ववित् मातरं सेवमानस्तु विजहार नदीतटे शरासनं च सम्प्राप्तं विशिकाश्च शिलाशिताः तूणीरकवचं तस्मै दत्तं च अम्बिकया वने एतस्मिन् समये पुत्री काशीराजस्य सुप्रिया नाम्ना शशिकला दिव्या सर्वलक्षणसंयुता शुश्राव नृपपुत्रं तं वनस्थं च सुदर्शनं सर्वलक्षणसम्पन्नं शूरं काममिव अपरं बन्दीजनमुखात् श्रुत्वा राजपुत्रं सुसम्मतं चकमे मनसा तं वै वरं वरयितुं धिया स्वप्ने तस्याः समागम्य जगदम्बा निशान्तरे उवाच वचनं च इदं समाश्वास्य सुसंस्थिता वरं वरय शुश्रोणि मम भक्तः सुदर्शनः सर्वकामप्रदः ते तु वचनात् मम भामिनी एवं शशिकला दृष्ट्वा स्वप्ने रूपं मनोहरम् अम्बाया वचनं स्मृत्वा जगर्ष वृषमानिनी उत्थिता सा मुदा युक्ता पृष्ठा मात्रा पुनः पुनः प्रमोदे कारणम्बाला न उवाच अतित्रपान्विता जहासमुदमापन्ना स्मृत्वा स्वप्नं मुहुर्मुहुः सखीं प्राह तदा अन्यां वै स्वप्नवृत्तं सुविस्तरं कदाचित् सा विहारार्थम् अवाप उपवनं शुभं सखी युक्ता विशालाक्षी चम्पकैः उपशोभितं पुष्पाणि चिन्वती बाला चम्पक अधः स्थिता अबला अपश्यत् ब्राह्मणं मार्गे आगच्छन्तं त्वरितान्वितं तं प्रणम्य द्विजं श्यामा बभाषे मधुरं वचः कुतः देहात् महाभाग कृतम् आगमनं त्वया कुतः देशात् महाभाग कृतम् आगमनं त्वया द्विज उवाच भारद्वाज आश्रमात् बाले नूनम् आगमनं मम जातं वै कार्ययोगेन किं पृच्छसि वदस्व मे शशिकला उवाच तत्र आश्रमे महाभाग वर्णनीयं किमस्ति वै लोक अतिगतं विशेषेण प्रेक्षणीयतमं किल ब्राह्मण उवाच ध्रुवसन्धिसुतः श्रीमान् आस्ते सुदर्शनः नृपः यथार्थनामा शुश्रोणि वर्तते पुरुषोत्तमः तस्य लोचनम् अत्यन्तं निष्फलं प्रतिभाति मे येन दृष्टः न वामोरु कुमारः तु सुदर्शनः एकत्र निगता दात्रा गुणाः सर्वे सिसृक्षुणां गुणानाम् आखरं द्रष्टुं मन्ये तेनैव कौतुकात् तव योग्यः कुमारो असौ भर्ता भवितुमर्हति योगः अयं विहितः अपि आसीत् मणिकाञ्चनयोः इव इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे विश्वामित्रकथा उत्तरं राजपुत्रस्य कामबीजप्राप्तिवर्णनं नाम सप्तदशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ अष्टादशोऽध्यायः व्यास उवाच श्रुत्वा तद्वचनं श्यामा प्रेमयुक्ता बभूवः प्रतस्ते ब्राह्मणाः तस्मात् स्थानात् उक्त्वा समाहितः सा तु पूर्व अनुरागात् वै मग्ना प्रेम्णा अतिचञ्चला कामबाण आहता इव आस गते तस्मिन् द्विजोत्तमे अथ कामार्दिता प्राह सखीं छन्दानुवर्तिनी
विकारस्य समुत्पन्नः देहे यश्रवणातनो अज्ञातरसविज्ञानं कुमारं कुलसम्भवं दुनोति मदनपापः किं करोमि क्व यामि च स्वप्नेषु वा मया दृष्टः पञ्चबाणैव परः तपते मे मनो अत्यर्थं विरहाकुलितं मृदु चन्दनं देहलग्नं मे विषवद्भाति भामिनी स्रगियं सर्पवच्चैव चन्द्रपादाश्च वह्निवत् न च हर्मे वने शम्मे दीर्घिकायां न पर्वते न दिवा न दिशा निशायां वा न सुखं सुखसाधनैः न शय्या न च ताम्बूलं न गीतं न च वादनं प्रीणयन्ति मनो मे अद्य न तृप्तेन मम लोचने प्रयामि अद्य वने तत्र यत्र असौ वर्तते षटः बीतासि कुललज्जायाः परतन्त्र्या पितुः तथा स्वयंवरं पिता मे अद्य न करोति करोमि किं दास्यामि राजपुत्राय कामं सुदर्शनाय वै सन्ति अन्ये पृथ्वीपालाः शतशः संवृतहृदयः रमणीयाः न मे ते अद्य राज्यहीनः अपि असौ मतः व्यास उवाच एकाकी निर्धनश्चैव बलहीनः सुदर्शनः वनवासी फल आहारः तस्याः चित्ते सुसंस्थितः वाग्बीजस्य जपात् सिद्धिः तस्या एषा अपि उपस्थिता सः अपि ध्यानपरः अत्यन्तं जजाप मन्त्रमुत्तमं स्वप्ने पश्यति असौ देवीं विष्णुमायामखण्डितां विश्वमातरमव्यक्तां सर्वसम्पत्कर अम्बिकाम् शृङ्गवेरपुर अध्यक्षः निषादः समुपेत्य तं ददौ रथवरं तस्मै सर्व उपस्कर संयुतं चतुर्भिः तुरगैः युक्तं पताका वरमण्डितं जैत्रं राजसुतं ज्ञात्वा ददौ च उपायनं तथा सः अपि जग्राह तं प्रीत्या मित्रत्वेन सुसंस्थितं वन्यैः फलमूलफलैः सम्यक् अर्चयामास शम्बरं कृत आतिथ्ये गते तस्मिन् निषाद अधिपतौ तदा मुनयः प्रीतियुक्ताः ते तमुचुः तापसाः मितः राजपुत्रः ध्रुवं राज्यं प्राप्स्यसि त्वं च सर्वथा स्वल्पैः अहोभिः अव्यग्रह प्रतापात् न अत्र संशयः प्रसन्ना ते अम्बिकादेवी वरदा विश्वमोहिनी सहायस्तु सुसम्पन्नः न चिन्तां कुरु सुव्रत मनोरमां तथा ऊचुस्ते मुनयः संश्रितव्रताः पुत्रस्ते अद्य धराधीशः भविष्यति शुचिस्मिते सा तान् उवाच तन्वङ्गी वचनं वः अस्तु सत्फलं दासो अयं भवतां विप्राः किं चित्रं सदुपासनात् न सैन्यं सचिवाः कोशः न सहायश्च कश्चन केन योगेन पुत्रा मे राज्यं प्राप्तुमिहार्हति आशीर्वादेश्च वः नूनं पुत्रो अयं मे महीपतिः भविष्यति न सन्देहः भवन्तः मन्त्रवित्तमाः व्यास उवाच यथा रूढः स मेधावी यत्र याति सुदर्शनः अच्छौहिणी समावृतः इव आभाति स तेजसा प्रतापो मन्त्रबीजस्य न अन्यः कश्चन भूवते एवं वै जपतस्तस्य प्रीतियुक्तस्य सर्वथा सम्प्राप्य सद्गुरोः बीजं कामराजाख्यम् अद्भुतं जपेत् यस्तु शुचिः शान्तः सर्वकामानवाप्नुयात् न तदस्ति पृथिव्यां वा दिवि वापि सुदुर्लभं प्रसन्नायाः शिवायाश्च यद् अप्राप्यं नृपोत्तम ते मन्दाः ते अतिदुर्भाग्याः रोगैः ते सम् अभिद्रुताः येषां चित्ते न विश्वासः भवेत् अम्ब अर्चनादिषु या माता सर्वदेवानां युगादौ परिकीर्तिता आदिमाता इति विख्याता नाम्ना तेन कुरुद्वः बुद्धिकीर्ति धृति लक्ष्मीः शक्तिः श्रद्धा मतिः स्मृतिः सर्वेषां प्राणिनां सा वै प्रत्यक्षं वै विभासते न जानन्ति नरा ये वै मोहिताः मायया किल न भजन्ति कुतर्कज्ञाः देवीं विश्वेश्वरीं शिवां ब्रह्मा विष्णुस्तथा शुम्भः वासवः वरुणः यमः वायुरग्निः कुबेरश्च त्वष्टा पूषा अश्विनौ भगः आदित्या वसवः रुद्राः विश्वे देवाः मरुद्गणाः सर्वे ध्यायन्ति तां देवीं सृष्टिस्थिति अन्तकारिणीं को न सेवेत विद्वान् वै तां शक्तिं परमात्मिकां सुदर्शनेन सा ज्ञाता देवी सर्वार्थदा शिवा ब्रह्मा एव स अति दुष्प्राप्य विद्या अविद्यास्वरूपिणी योगगम्या पराशक्तिः मुमुक्षूणां च वल्लभा परमात्मस्वरूपं को वेत्तुम् अर्हति तां विना या सृष्टिं त्रिविधां कृत्वा दर्शयति अखिलात्मने सुदर्शनः तु तां देवी मनसा परिचिन्तयन् राज्यलाभात् परं प्राप्य सुखं वै कानने स्थितः सा अपि चन्द्रकला अत्यर्थं कामबाणप्रपीडिता नाना उपचारैः अनिशं ददार दुःखितं वपुः तावत् तस्याः पिता ज्ञात्वा कन्यां पुत्रवरार्थिनीं सुबाहुः कारयामास स्वयंवरम् अतन्द्रितः स्वयंवरस्तु त्रिविधः
विद्वद्भिः परिकीर्तितः राज्ञां विवाहयोग्यः अभै न अन्येषां कथितः किल इच्छा स्वयंवरश्च एकः द्वितीयश्च पण अभिदः यथा रामेण भग्नं वै त्रयम्बकस्य शरासनं तृतीयः शौर्यशुल्कश्च शूराणां परिकीर्तितः इच्छा स्वयंवर तत्र चकार नृपसप्तमः शिल्पिभिः कारिता मञ्चाः शुभैः आस्तरणैः युताः ततश्च विविध आकाराः सुक्लृप्ताः सभ्यमण्डपाः एवं कृते अतिसंभारे विवाहार्थं सुविस्तरे सखीं शशिकला प्राह दुःखिता चारुलोचना इदं ते मातरं ब्रूहि त्वम् एकान्ते वचो मम मया वृतः पतिः चित्ते ध्रुवसन्धिसुतः शुभः न अन्यं वरं वरिष्यामि तमृते वै सुदर्शनं समे भर्ता नृपसुतः भगवत्या प्रतिष्ठितः व्यास उवाच इत्युक्त्वा स सखी गत्वा मातरं प्राहसत्वरा वैदर्भीं विजने वाक्यं मधुरं मञ्जुभाषिणी पुत्री ते दुःखिता प्राह साध्वी त्वां मन्मुखेन यत् शृणु त्वं कुरु कल्याणी तद्हितं त्वरिता अधुना भारद्वाज आश्रमे पुण्ये ध्रुवसन्धिसुतो अस्ति यः समे भर्ता वृतः चित्ते न अन्यं भूपं वृणोमि अहं व्यासोवाच राज्ञी तद्वचनं श्रुत्वा स्वपतौ गृहमागते निवेदयामास तदा पुत्री वाक्यं यथा ततं तच्छ्रुत्वा वचनं राजा विस्मितः प्रहसन्मुखो भार्याम् उवाच वैदर्भीं सुबाहुः तु ऋतं वचः सुभ्रू जानासि बालो असौ राज्यात् निष्कासितः वने एकाकी सह मात्रा वै वसते निर्जने वने तत्कृते निगतः राजा वीरसेनः युधाजिता स कथं निर्धनः भर्ता योग्यः स्यात् चारुरोचने ब्रूहि पुत्रीं ततो वाक्यं कदाचिदपि विप्रियम् आगमिष्यन्ति राजानः स्थितिमन्तः स्वयंवरे इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे शशिकलया मातरं प्रति सन्देशप्रेषणं नाम अष्टमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अत एकोनविंशोऽध्यायः। व्यास उवाच भर्त्रा सा अभिहिता बालां पुत्रीं कृत्वा अङ्कसङ्ख्या संस्थिताम् उवाच वचनं श्लक्ष्णं समाश्वास्य शुचिस्मितां किमृता सुदति त्वं हि विप्रियं मम भाषसे पिता ते दुःखमाप्नोति वाक्येन अनेन सुव्रते सुदर्शनः दुर्भाग्यः राज्यभ्रष्टः निराश्रयः बलकोशविहीनश्च परित्यक्तः तु बान्धवैः मात्रा सह वनं प्राप्तः फलमूलाशनः कृशः न ते योग्यः वरो अयं वै वनवासी च दुर्भगः राजपुत्राः कृतप्रज्ञाः रूपवन्तः सुसम्मताः तव अर्हाः पुत्री सन्ति अन्ये राजचिह्नैः अलङ्कृताः भ्राता अस्य वर्तते कान्तः स राज्यं कौसलेषु वै करोति रूपसम्पन्नः सर्वलक्षणसंयुतः अन्यच्च कारणं शुभ्रो शृणु यच्च मया श्रुतं युधाजित् सततं तस्य वधकामः अस्ति भूमिपः दौहित्रः स्थापितः तेन राज्ये कृत्वा अतिसङ्गरं वीरसेनं नृपं कृत्वा सम्मन्त्रय सचिवैः सह भारद्वाज आश्रमं प्राप्तुं हन्तुकामः सुदर्शनं मुनिना वारितः पश्चात् जगाम निजमन्दिरं शशिकला उवाच मातर्मम वीप्सितः कामं वनस्थः अपि नृपात्मजः शर्यातिवचनेन एव सुकन्या च पतिव्रता च्यवनं च यथा प्राप्य पतिशुश्रूषणे रथा पतिशुश्रूषणं स्त्रीणां स्वर्गदं मोक्षदं तथा अकैतवकृतं नूनं सुखदं भवति स्त्रियाः भगवत्या समादिष्टं स्वप्ने वरमनुत्तमं तं हृदे अहं कथं च अन्यं संश्रयामि नृपात्मजं मच्चित्तभित्तौ लिखितः भगवत्या सुदर्शनः तं विहाय प्रियं कान्तं करिष्ये अहं न च अपरं व्यास उवाच प्रति आदिष्टा अथ वैदर्भी तया बहु निदर्शनैः भर्तारं सर्वमाचष्ट पुत्रया उक्तं वचनं वृषं विवाहस्य दिनात् अर्वाक् आप्तं श्रुतसमन्वितं द्विजं शशिकला तत्र प्रेषयामास सत्वरं यथा न वेद मे तात तथा गच्छ सुदर्शनं भारद्वाज आश्रमे ब्रूहि मद्वाक्यात् तरसा विभो पित्रा मे संवृतः कामं मदर्थेन स्वयंवरः आगमिष्यन्ति राजानः बलयुक्ताः हि अनेकशः मया त्वं वै वृतश्चित्ते सर्वदा प्रीतिपूर्वकं भगवत्या समादिष्टः स्वप्ने मम सुरोपम विषम् अग्नि हुताशेव प्रपतामि प्रदीपिते वरये त्वदृते न अन्यं पितृभ्यां प्रेरितापि वा मनसा कर्मणा वाचा संवृतः त्वं
मया वरः भगवत्याः प्रसादेन शर्म आवाभ्यां भविष्यति आगन्तव्यं त्वया अत्रैव दैवं कृत्वा परं बलं यद् अधीनं जगत्सर्वं वर्तते स चराचरं भगवत्या यदा आदिष्टं न तन्मिथ्या भविष्यति यद्वशे देवताः सर्वाः वर्तन्ते शङ्करादयः वक्तव्योऽसौ त्वया ब्रह्मन् एकान्ते वै नृपात्मजः यदा भवति ते मे कार्यं तत् कर्तव्यं त्वया अनघ इत्युक्त्वा दक्षिणं दत्त्वा मुनिः व्यापारितः तया गत्वा सर्वं निवेद्य आशु तत्र प्रत्यागतः द्विजः सुदर्शनस्तु तत् ज्ञात्वा निश्चयं गमने तदा चकार मुनिना तेन प्रेरितः परम आदरात् व्यास उवाच गमनाय उद्यतं पुत्रं तमुवाच मनोरमा वेपमाना अधिदुःखार्ता जातत्रासा अश्रुलोचना कुत्र गच्छसि पुत्र अद्य समाजे भूभृतां किल एकाकीकृतवैरश्च किं विचिन्त्य स्वयंवरे विदाजित् हन्तुकामः त्वां समेष्यति महीपतिः न ते अन्यो अस्ति सहायश्च तस्मात् मा व्रज पुत्रक एकपुत्र अतिदीनास्मि तव आधारा निराश्रया न अर्हसि त्वं महाभागा निराशां कर्तुम् अद्य मां पिता मे निगतः येन सह अपि तत्र आगतः नृपः एकाकिनं गतं तत्र युधाजित् त्वां हनिष्यति सुदर्शन उवाच भवितव्यं भवति एव न अत्र कार्याविचारणा आदेशाच्च जगन्मातुः गच्छामि अद्य स्वयंवरे मा शोकं कुरु कल्याणी क्षत्रिया असि वरानने न बिभेमि प्रसादेन भगवत्याः निरन्तरम् व्यास उवाच इत्युक्त्वा रथम् आरुह्य गन्तुकामं सुदर्शनं दृष्ट्वा मनोरमा पुत्रम् आशीभिः च अन्वमोदयत् अग्रतस्ते अम्बिका पातु पार्वती पातु पृष्ठतः पार्वती पार्श्वयोः पातु शिवा सर्वत्र साम्प्रतं वाराही विषमे मार्गे दुर्गा दुर्गेषु कर्हिचित् कालिका कलहे घोरे पातु त्वां परमेश्वरी मण्डपे तत्र मातङ्गी तथा सौम्या स्वयंवरे भवानी भूपमध्ये तु पातु वां भवमोचनी गिरिजा गिरिदुर्गेषु चामुण्डा चत्वरेषु च कामगा काननेषु एवं रक्षतु त्वां सनातनी विवादे वैष्णवी शक्तिः वृत्तात् त्वं रघुद्वः भैरवी च रणे सौम्य शत्रूणां वै समागमे सर्वदा अशेषु पातु त्वां भुवनेश्वरी महामाया जगद्धात्री सच्चिदानन्दरूपिणी व्यास उवाच इत्युक्त्वा तं तदा माता वेपमाना भयाकुला उवाच अहं त्वया सार्धम् आगमिष्यामि सर्वदा निमिष अर्धं विना त्वां वै न अहं स्थातुमिह उत्सहे सहैव नय मां वत्स यत्र ते गमने मतिः इत्युक्त्वा निःसृता माता दात्रेयी संयुता तदा विप्रैः दत्त आशिषः सर्वे निर्ययुः हर्षसंयुताः वाराणस्यां ततः प्राप्तः रथेन एकेन राघवः ज्ञातः सुबाहुना तत्र पूजितश्च अर्हणादिभिः निवेशार्थं गृहं दत्तम् अन्नपानादिकं दत्ता सेवकं अनुज्ञाप्य परिचर्यार्थम् एव च मिलितासु अथ राजानः नानादेशाधिपाः किल इदाजिदपि सम्प्राप्तः दौहित्रेण समन्वितः करुष अधिपतिः चैव तदा मद्रेश्वरः नृपः सिन्धुराजः तथा वीरः योद्धा माहिष्मतीपतिः पाञ्चालः पर्वतीयश्च कामरूपः अतिवीर्यवान् कर्णाटक चोळदेशीयः वैदर्भश्च महाबलः अक्षौहिणी त्रिषष्टिश्च मिलिता संख्यया तदा वेष्टिता नगरी सा तु सैन्यैः सर्वत्र संस्थितैः एते च अन्ये च बहवः स्वयंवरदिदृक्षया मिलिताः तत्र राजानः वरवारणसंयुताः अन्योन्यं नृपपुत्रास्ते इत्यूचुः मिलिताः तदा सुदर्शनः नृपसुतः हि आगतः अस्ति निराकुलः एकाकी रथमारुह्य मात्रा सह महामतिः विवाहार्थमिह आयातः काकुस्तः किन्नु साम्प्रतम् एतान् राजसुतान् त्यक्त्वा स सैन्यान् स आयुधान् अथ किं एनं राजपुत्री स वरिष्यति महाभुजं युधाजित् अथ राजेशः तानुवाच महीपतिम् अहं येनं हनिष्यामि कन्यार्थे न अत्र संशयः केरलाधिपतिः प्राह तं तदा नीतिसत्तमः न अत्र युद्धं प्रकर्तव्यं राजन् इच्छा स्वयंवरे बलेन हरणं नास्ति न अत्र शुल्कस्वयंवरः कन्या इच्छया अत्र वरणं विवादः कीदृशस्तु इह अन्यायेन त्वया पूर्वम् असौ राज्यात् प्रवासितः दौहित्र्या अर्पितं राज्यं बलवत् नृपसत्तम
काकुस्तः अयं महाभाग कोसलाधिपतेः सुतः कथं येनं राजपुत्रं हनिष्यसि निरागसं लप्स्यसे तत्फलं नूनम् अनयस्य नृपोत्तम शास्ता अस्ति कश्चिद् आयुष्मन् जगतो अस्य जगत्पतिः धर्मो जयति न अधर्मः सत्यं जयति न अनृतं मा अनयं कुरु राजेन्द्र त्यज पापमतिं किल दौहित्रः तव सम्प्राप्तः सः अपि रूपसमन्वितः राज्ययुक्तः तथा श्रीमान् कथं तं न वरिष्यति अन्ये राजसुताः कामन् वर्तन्ते बलवत्तराः कन्या स्वयंवरे कन्या स्वीकरिष्यति साम्प्रतं वृते तथा विवादः कः प्रवदन्तु महीभुजः परस्परं विरोधो अत्र न कर्तव्यः विजानता इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे राजसंवादवर्णनं नाक एकोनविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ विंशोऽध्यायः। व्यास उवाच इति वादिनी भूपाले केरल अधिपतौ तदा प्रत्युवाच महाभाग युधाजिदपि पार्थिवः नीतिः एषा महीपाल यद्ब्रवीति भवानिः समाजे पार्थिवानां वै सत्यवाक् विजितेन्द्रियः योग्येषु वर्तमानेषु कन्या रत्नं कुलोद्वः अयोग्यो अर्हति भूपाल न्यायो अयं तव रोचते भागं सिंहस्य गोमायुः भोक्तुम् अर्हति वा कथं तथा सुदर्शनो अयं वै कन्या रत्नं किम् अर्हति बलं वेदो हि विप्राणां भूभुजां चापजं बलं किम् अन्यायं महाराज ब्रवीमि अहमिह अधुना बलं शुल्कं यथा राज्ञां विवाहे परिकीर्तितं बलवान् एव गृह्णातु न अबलस्तु कदाचन तस्मात् कन्यापणं कृत्वा नीतिः अत्र विधीयताम् अन्यथा कलहः कामं भविष्यति महीभुजाम् एवं विवादे संवृत्ते राज्ञां तत्र परस्परम् आहूतः तु सभामध्ये सुबाहुः नृपसत्तमः समाहूय नृपाः सर्वे तम् ऊचुः तत्त्वदर्शिनः राजनीतिः त्वया कार्या विवाहे अत्र समाहिता किं ते चिकीर्षितं राजन् तद्वदस्व समाहितः पुत्र्याः प्रदानं कस्मै ते रोचते नृपचेतसि सुबाहुरुवाच पुत्र्या मे मनसा कामं मृतः किल सुदर्शनः मया निवारिता अत्यर्थ न सा प्रत्येति मेवचः किं करोमि सुतायाः मेन वशे वर्तते मनः सुदर्शनः तथा एकाकी सम्प्राप्तः अस्ति निराकुलः। व्यास उवाच सम्पन्नभूभुजः सर्वे समाहूय सुदर्शनम् ऊचुः समागतं शान्तम् एकाकिनम् अतन्द्रिताः राजपुत्र महाभाग केन आहूतो असि सुब्रत एकाकी यः समायातः समाजे भूभृतामिह न वै सैन्यं न सचिवाः न कोशो न बृहद्बलं किम् अर्थं च समायातः तत्त्वं ब्रूहि महामते युद्धकामाः नृपतयः वर्तन्ते अत्र समागमे कन्यार्थं सैन्यसम्पन्नाः किं त्वं कर्तुमिह इच्छसि भ्राता ते सुबलः शूरः सम्प्राप्तः अस्ति जिगृक्षया युधाजित् च महाबाहुः साहाय्यं कर्तुमागतः गच्छ वा तिष्ठ राजेन्द्र याता तथ्यम् उदाहृतं त्वयि सैन्यविहीने च यथा इष्टं कुरु सुव्रत। सुदर्शन उवाच न बलं न सहायः मे न कोशो दुर्गसंश्रयः न मित्राणि न सौहार्दी न नृपा रक्षका मम अत्र स्वयंवरं श्रुत्वा द्रष्टुकामः इह आगतः स्वप्ने देव्या परितो अस्मि भगवत्या न संशयः न अन्यत् चिकीर्षितं मया अद्य माम् आह जगदीश्वरी तया यद्विहितं तच्च भविता अद्य न संशयः न शत्रुः अस्ति संसारे कोऽपि अत्र जगदीश्वराः सर्वत्र पश्यतो मे अद्य भवानीं जगदम्बिकाम् स यः करिष्यति शत्रुत्वं मया सह नृपात्मजाः शास्ता तस्य महाविद्या न अहं जानामि शत्रुतां यद्भावि तद्वै भविता न अन्यथा नृपसत्तमाः का चिन्ता हि अत्र कर्तव्या दैवाधीनः अस्मि सर्वदा देवभूतमनुष्येषु सर्वभूतेषु सर्वदा सर्वेषां तत्कृता शक्तिः न अन्यथा नृपसत्तमाः सा यं चिकीर्ष्यते भूपं तं करोति नृपाधिपाः निर्धनं वा नरं कामं का चिन्ता वै तदा मम तां ऋते परमां शक्तिं ब्रह्म विष्णुहरादयः न शक्ताः स्पन्दितुं देवाः का चिन्ता मे तदा नृपाः अशक्तः वा स शक्तः वा यादृशः तादृशस्तु अहं तद् आज्ञया नृपाः अद्य एव सम्प्राप्तो अस्मि स्वयंवरे या यदिच्छति तत्कुर्यात् मम किं चिन्तनेन वै न अत्र शङ्का प्रकर्तव्या सत्यमेतद्ब्रवीमि अहं जये पराजये लज्जा न मे अत्र अणुवपि पार्थिवाः भगवत्याः तु लज्जा अस्ति तद् अधीनः अस्मि सर्वथा। व्यास उवाच इति तस्य तदाकर्ण्य वचनं राजसत्तमाः ऊचुः परस्परं प्रेक्ष्य निश्चयज्ञाः नराधिपाः सत्यमुक्तं त्वया साधो न मिथ्या कर्हिचित् भवेत् तथापि उज्जयिनीनाथः त्वां हन्तुं
परिकाङ्क्षति त्वत्कृतेन दयादिष्टाः त्वां ब्रवीमः महामते यदुक्तं तत्त्वया कार्यं विचार्य मनसा अनग। सुदर्शन उवाच सत्यमुक्तं भवद्भिः च कृपावद्भिः सुहृज्जनैः किं ब्रवीमे पुनर्वाक्यम् उक्त्वा नृपतिः सत्तमाः न मृत्युः केनचिद्भाव्यः कस्यचित् वा कदाचन दैवाधीनम् इदं सर्वं जगत्स्थावरजङ्गमं स्ववशो अयं न जीवः अस्ति सर्वकर्मवशगः सदा तत् कर्म त्रिविधं प्रोक्तं विद्वद्भिः तत्त्वदर्शिभिः सञ्चितं वर्तमानं च प्रारब्धं च तृतीयकं कालकर्मस्वभावैश्च ततं सर्वमिदं जगत् न देवः मानुषं हन्तुं शक्तः काल आगमं विना हतं निमित्तमात्रेण हन्ति कालः सनातनः यथा पिता मे निहतः सिंहेन अमित्रकर्षणः तथा मातामहः अपि एवं युद्धे युधाजिताहतः यत्न कोटिं प्रकुर्वाणः हन्यते दैवयोगतः जीवेद्वर्षसहस्राणि रक्षणेन विना नरः न अहं बिभेमि धर्मिष्ठाः कदाचिच्च युधाजितः दैवमेव परं मत्वा सुस्थितो अस्मि सदा नृपाः स्मरणं सततं नित्यं भगवत्याः करोमि अहं विश्वस्य जननी देवी कल्याणं सा करिष्यति पूर्व अर्जितं हि भोक्तव्यं शुभं वापि अशुभं तथा स्वकृतस्य च भोगेन कीदृक् शोकः विजानतां स्वकर्मफलयोगेन प्राप्य दुःखम् अचेतनः निमित्तकारणे वैरं करोति अल्पमतिः किल न तथाहं विजानामि वैरं शोकं भयं तथा निःशङ्कमिव सम्प्राप्तः समाजे भूभृतामिह एकाकी दृष्टकामो अहं स्वयंवरम् अनुत्तमं भविष्यति च यद्भाव्यं प्राप्तो असि चण्डिका आज्ञया भगवत्या प्रमाणं मे न अन्यं जानामि सम्यतः तत्कृतं च सुखं दुःखं भविष्यति च न अन्यथा युधाजित् सुखम् आप्नोतु न मे वैरं नृपोत्तमाः यः करिष्यति मे वैरं स प्राप्स्यति फलं तथा व्यास उवाच इत्युक्ताः ते तथा तेन सन्तुष्टाः बुभुजः स्थिताः सोऽपि स्वम् आश्रमं प्राप्य सुस्थितः सम्बभूवः अपरे अग्नि शुभे काले नृपाः सम्मन्त्रिताः किल सुबाहुना नृपेण अत रुचिरे वै स्वमण्डपे दिव्य आस्तरणयुक्तेषु मञ्जेषु रचितेषु च उपविष्टाश्च राजानः शुभ अलङ्करणैः युताः दिव्यवेषधराः कामं विमानेषु अमरा इव दीप्यमानाः स्थिताः तत्र स्वयंवर दिदृक्षया इति चिन्तापराः सर्वे कदा सापि आगमिष्यति भाग्यवन्तं नृपश्रेष्ठं श्रुतपुण्यं वरिष्यति यदा सुदर्शनं दैवात् स्रजा सम्भूषयेत् इह विवादः वै नृपाणां च भविता न अत्र संशयः इत्येवं चिन्तयमानाः ते भूपाः मञ्जेषु संस्थिताः वादित्रघोषः सुमहान् उत्थितः नृपमण्डपे अथ काशीपतिः प्राह सुतां स्नातां सु अलङ्कृतां मधुकमाला संयुक्तां क्षौमवास विभूषितां विवाह उपस्करैः युक्तां दिव्यां सिन्धुसुतोपमां चिन्तापरां सुवसनां स्मितपूर्वम् इदं वचः उत्तिष्ठ पुत्री सुनसे खरे धृत्वा शुभां सृजं व्रज मण्डपमध्ये अद्य समाजं पश्य भूभुजां गुणवान् रूपसम्पन्नः कुलीनश्च नृपोत्तमः तव चित्ते वसेत्यस्तु तं वृणुष्व सुमध्यमे देशदेशाधिपाः सर्वे मञ्जेषु रचितेषु च संविष्टाः पश्य तन्वङ्गी वरयस्व यथा रुचि व्यास उवाच तं तथा भाषमाणं वै पितरं मितभाषिणी उवाच वचनं बाला ललितं धर्मसंयुतं शशिकला उवाच न अहं दृष्टपते राज्ञां गमिष्यामि पितः किल कामुकानां नरेशानां गच्छन्ति अन्याश्च योषितः धर्मशास्त्रे श्रुतं तात मया इदं वचनं किल एक एव वरो नार्यः निरीक्ष्य स्यात् न च अपरः सती त्वं निर्गतं तस्याः या प्रयाति बहुनत संकल्पयन्ति ते सर्वे दृष्ट्वा मे भवतात्तु इति स्वयंवरे स्रजं धृत्वा यदा आगच्छति मण्डपे सामान्या सा तदा जाता कुलटा इव अपरावधूः वारस्त्री विपणे गत्वा यथा वीक्ष्य नरान् स्थितान् गुण अगुणपरिज्ञानं करोति निजमानसे न एकभावा यथा वेश्या वृथा पश्यति कामुकं तथा अहं मण्डपे गत्वा कुर्वे वारस्त्रिया कृतं
वृद्धैः एतैः कृतं धर्म न करिष्यामि साम्प्रतं पत्नीव्रतं तथा कामं करिष्ये अहं धृतव्रता सामान्या प्रथमं गत्वा कृत्वा सङ्कल्पितं बहुः वृणोति च एकं तद्वत् वै वृणोमि कथम् अद्य वै सुदर्शनः मया पूर्वं वृतः सर्वात्मना पितः तं वृतेन अन्यथा कर्तुम् इच्छामि नृपसत्तम विवाहविधिना देहि कन्यादानं शुभे दिने सुदर्शनाय नृपते यदीच्छसि शुभं मम इति देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे स्वापितरं प्रति शशिकलावाक्यं नाम 20ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।